सीतापदे राम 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 राम। श्री राम नाम संकीर्तन की जय। गोपिका जीवन स्मरण गोविंदा गोविंदा। जय जानकांत स्मरण जय जय राम राम। हर नम पार्वतीपति हर महादेव सिद्धि विनायक स्वामी की जय। अंशुल स्वामी की जय। सदगुरु महाराज की जय। सकल साधु मंडल की जय। அதாவது ஸ்ரீமத் பாகவதத்துல 11வது ஸ்கந்தம் முதல் அத்தியாயம் பாராயணம் பண்ணணும். பாராயணம் பண்ணலாமா? ஹரே கிருஷ்ணா. வாசுதேவா நாராயணா कृष्णा वासुदेव नारायण राम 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 राम। ओम नमो भगवते वासुदेवाय। श्रीमद् भागवत महापुराणम् एकादश स्कंदः अथ प्रथमोऽध्यायः। श्री बादरायणिर्वाच कृत्वा दैत्यवधं कृष्णः सरामहो यद्विर्गतः भव अवतारयत् बालं च विष्टं जनेन कलिं योगविदः सुबह पाण्डुसुतः सपत्निर् च्योत्योदहेरणकं चक्र च्योत्योद हेरणभज ग्रहणादिभिस्तान्य प्रतः निमित्तम् इतरे तरदः समेत हत्वान् रमाण निरहरत् शिदिवारवेशः बहुवार राजकृतना यदिभिर्निरस्यः वप्तैः स्वबाहुभिर् आचिन्तयत् अप्रमेयः वन्द्य आवणिर्नडः कदः अन्य अप्यगतं हि भारं यत्यातवं कुलमहः अविशक्यमास्ते नैवान् यदः परिभव अस्यं भवेत् कथञ्चिन् मत्संशयस्य विभवन् अहर्णस्य नित्यम् अन्धकालिं यदुकुलस्य विदाय वेणुस्तम्भस्यं वक्ष्णिमिव शान्तिमुपैमि दाम एवं व्यवसितरासन मध्य सत्यसङ्कल्पैश्वरः साभव्याचेन विप्राणं सञ्जह्रे स्वकुलं विभुः स्वमृत्या लोकलावण्य निर्मुक्त्वा लोचनं रणमगिर्भिस्ताः स्मरतां चित्तं यदिस्तां नीक्षतां क्रियाः आचित्य यत्यं सश्लोकं विदत्यः ह्यञ्जसा नुगौ तमाणयः तरिष्यन्तीत्यागत् स्वं पदमेश्वरः राजवाच ब्रह्मज्ञानं मदञ्जानं नित्यं वृत्तोपसेविनां प्रभावः कथम् अभूत् वृष्टीणां कृष्णचेतसां यन्निमित्तः सवै सावहो यातृशो त्वजसत्तमः कथमेकात्मनां भेदः एतत् सर्वं पदस्पदं तस्मै मे। शिशुवाच विप्रतभः सकलसुन्दर सन्निवेशं कर्माचरणभवेः सुमङ्गलम् आप्तगामः आस्ताय दाम रममाणम् उदारकीर्तिः सफर्तमैच्छत कुलम् सिद्धकृत्यशेषः कर्माणि पुण्यनिवहानि सुमङ्गलानि गायज्जगत् कालिमला अपहराणि कृत्वा कालात्मनः निवसता यदुदेवे गेहे पिण्डारकं समकमण्डमुळैः निसृष्टाः विश्वामित्रसिद्धः कण्वौ दुर्वासा भृगुरङ्गिराः काश्यप वामदेव अत्र वसिष्ठो नारदादयः क्रीडन्तस्तान् उपव्रज कुमार यदनन्तलः भवसंकृह्य प्रचुर अविनीता विनीतवत् देवेश यत्वा स्त्रीवेशः साम्बं जाम्बवती सुतम् एषा पृच्छति वो विप्रः अन्तर्पत्न्या असीतीक्षणा प्रश्नमिलज्जते साक्षात् प्राप्नुतां प्रपृदामोघदर्शनाः प्रशोष्यन्ति पुत्रकामः किंचित् सञ्जनयिष्यति। एवं प्रलप्ता मुनयस्ताणुचो कुपितान्तवः जनयिष्यति वो वृन्तः मुसलं कुलनाशनं जनयिष्यति वो वन्तां मुसलं कुलनाशनं तत्त्वते अधि सान्द्रस्ता विमुच्यः सहसोदरं साम्बस्य ततस्तस्मिन् मुसलं कल्वयस्मयं किं कृतमन्दवाक्येन किं वदिष्यन्ति नो जनाः यदि विफलिता गेहनादाय मुसल्मेयुः तच्च वणीय सदसि परिम्लानं मुखश्रियः ताक्तः अवेत याञ्चक्रुः सर्वयादव सन्निधौ श्रुत्वामोघं विप्रसादं दृष्ट्वा च मुसलमृवः विस्मिता भयसन्द्रस्तः बभूवुर्द्वारगोगसः तच्च नयित्वा मुसलम यदुराजः स आहुगः समुद्रसरले प्रास्य लोहं चास्यावशेषितं कश्चन मत्स्यम् अकस्यलोहम चूर्णिः तरलिस्ततः मुख्यमानने कुबेलायमान् लक्ष्मणान् यासन् किलैरकाः मत्स्यगृहीतो मत्स्यग्नेर्जालेनान्यैः सहर्णवे तस्योदरगदं लोहं ससल्ये लुप्तः अकुरुत् भगवन् ज्ञात सर्वार्थ ईश्वराभि तदन्यता
कर्तुं नश्यति विप्रसावं कालरूपी अनुभवमोदते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितां एकादशस्कन्धे प्रथमोऽध्यायः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितां एकादशस्कन्धे प्रथमोऽध्यायः। श्री हरि नमः गोपिका जमन स्मरण गोविंद गोविंद जय चाणक्य स्मरण जय जय राम राम। आंजनेय स्वामी की जय। अद्वितीय अध्यायः। श्री उवाच गोविंद भुजगुप्तायां द्वारवत्यां गुरुत्वः गोविंद भुजगुप्तायां द्वारवत्यां गुरुत्वः आवसेन नारदो अवीक्ष्णं कृष्णोपासनरारसः कोणराजन् इन्द्रियावान् मुकुन्द चरणाम्बुजं न भजेत् सर्वतो मृत्युर्वास्यम् अमरोत्तमैः तमेकदत्ते वर्षे वसुदेवः गृहागतम् आच्छदं सुखमासीनम् अभिवाद्यादम् अब्रवीत्। वसुदेव उवाच भगवन् भवदो यात्रः स्पष्टैः सर्वदेहिनां प्रभुनां यदा पितुरुत्तमश्लोकवत्मनां बोधनं देवचरितं दुःखाय च सुखाय च सुखायै हि साधनं तादृशम् अच्युतात्मनां भजन्ति ये यदा देवाः अपि तथैव तान् चायव कर्म सचिवा साधवो दिनवत्सः ब्रह्मस्तथापि पृच्छामः धर्मान् भागवतांस्तव यान् श्रुत्वा सत्यः मत्यः मुच्येदः सर्वतोपयात् अहं किल पुराणन्तं प्रजातो भुवि मुक्तिदम् अवोचेयं न मोक्षायः मोहितः देवमायः यदा विचित्रव्यसनात् भवद्विश्वतोपयात् मोच्येम यद्यसैवादत्त तदा नः साधिवसुप्रत। शिशुवाच राजन्नेवं कृतप्रश्नो वसुदेवेन धीमता प्रीतस्तमाह देवर्षि हरिः संस्मारितो गुणैः। आदवाच सम्यक् एतत् व्यवसितं भवतः सात्वतः यत्प्रचस्य भागवतान् धर्मश्रम विश्वभावनान् श्रुतः अनुपठितो ज्ञात आतृतः वा अनुमोदितः सत्यपणाति सत्तर्मदेवः विश्वत्रुः अभिः तया परमकल्याणः पुण्यश्रवणे कीर्तनः स्मारितो भगवान् अत्यः देवो नारायणो मम अत्र उदाहरन्ति मेमम् इतिहासं पुरातनम् आश्रवणं च संवादं विदेहस्य महात्मनः प्रियवदनाम सुतो मनो स्वयंभुवस्य यः तस्याग्निस्तस्थतो ताभिर्षभस्तत्सुतस्मृतः तमः वासुदेवांसं मोक्षधर्मविवक्षया अवतीर्णो सुतसदं तस्य चित्तो ब्रह्मपारगं तेषामहि भरतो ज्येष्ठः नारायणपरायणः विख्यातं वर्षमेतत् यम्नाम्ना भारतम् अद्भुतं न भुक्तवाहं त्यक्ते मम निर्गतस्तपसा हरिं भारतम् अद्भुतं स भुक्तवाहं त्यक्ते मम निर्गतस्तपसा हरिं उदासीनस्तत्पदवीं लेवे वै जन्मभिस्त्रिभिः तेषां नवद्वीपपदयो अस्य समन्ततः कर्मतंत्र प्रणेदार्ह एकाशीतित्रिचादयः अभाभवन् महाभागमणिः ख्यातशंसिनः श्रमणः वातरसण आत्मविद्याविशारदाः। कविर्हरिरन्ध्रक्ष प्रबुद्ध पिपलायनः वेदि होत्राद त्रिमिणश्चमसः करभाजनः कविर्हरिरन्ध्रक्षः प्रबुद्ध पिपलायनः आविर्होत्राद त्रिमिणश्चमसः करभाजनः दयेदेः भगवत्रूपं यस्मिन् सदात्मकम् आत्मना अभ्यतिरेकेन पश्यन्तो वचनं महिम अव्यहदेष्टकतयः सुरसिद्धसाध्य गन्धर्व यक्ष नरकिन्नर नाकलोकान् मुक्ता चरन्ति मुनिचारणं बोधनादं विद्यातरत्वजगवां पवनानि कामं दयेकता निमेः सत्रम् उपजग्मुर् यदृच्छया विधायमानं ऋषिभिरम् अजनाभे महात्मनः तान् दृष्ट्वा सूर्यसङ्कासान् महाबाहवदान्तवः यजमानः अग्नयः प्रप्रः सर्वं एव उपतस्थिरे विदेहस्तान् अभिप्रेत्य नारायणपरायणान् प्रीतः सम्भोजयान् चक्रे आसनस्तान् यदार्थतः तान् रोचमानान् स्वरुचः ब्रह्मपुत्रोपमान् नभ अप्रच्य परमप्रीतः प्रश्रया वणतो ध्रुवः विदेह ब्रुवाच मन्ये भगवतः साक्षात् पार्षदनभो मधुत्विषः विष्णुबोधानि लोहणम पावनाय चरन्ति दुर्लभो मानुषो देहो देहिनां क्षणभङ्कुरः तत्रापि दुर्लभो मन्यः वैकुण्ठप्रियदर्शनम् अद आत्यन्तिकं क्षेमं पृच्छामो भवदो अनगाः संसारास्मिन् क्षणत्व अभिः सत्सङ्गः सेवतिर्नृणां धर्मं भागवतान् ब्रूद यदि नः श्रुतये क्षमं ये प्रसन्न प्रपन्नाय दास्यत्य आत्मानम् अप्यज श्रीनारदवाच एवं ते निमित्तः पृष्ठा वसुदेव महात्मः प्रतिभोज्य अपूर्वन् प्रीत्यः सदस्यत्वजं नृपम् कविर्वाच मन्य अवदश्यत् भयम् अच्युतस्य
पादं भुजौ उपासनमत्र नित्यं उक्तवत्र असदात्मभावात् निस्वात्मना यत्र निवर्तते बेहे ये वै भगवता प्रोक्त उपायः ह्यात्मलप्तये अंजपुंसम् अविदृशम् वित्ते भागवतान् हितान् अंजपुंसम् अविदृशम् वित्ते भागवतान् हितान् यान आस्ताय नरो राजन न प्रमाद्येत कल्किचित् दामनिमिल्यवान् यत्र न स्खलेन पदेदिह कायेन वाचा मनसेन्द्रिय बुद्ध्यात्मना वाणुस्मृतस्वभावात् करोति यत् सकलं परस्मै नारायणयेति समर्पयेत् वयं तदीय अभिनिवेशदं स्यात् एषा तपेतस्य विपर्ययो अस्मृतिः तन्माय यादव बुधः आवचेत्तम भक्तेः येषम गुरुदेवतात्मा आविद्यमानो अपपादिः तयो त्यादधियः स्वप्न मनोरथो यदा तत्कर्म संकल्प विकल्पकं मनोः बुधो निरन्त्यात् अभयं ततः स्यात् षण्मनु सुभद्राणि अदाङ्गबाणे जन्मानि कर्माणि च यानि लोके ईदानि नामानि तदत्तकानि गायनि विलज्जो विचरत् असङ्गः एवं मृतः स्वप्रिय नाम कीर्त्य जादान् राहोत्र चित्तयोच्चैः असत्यदो रोदिति रौदिकायति उन्मादवन नृत्यति लोकपाह्यः राम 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 हम वायुमक्तिम शरणम महिं च ज्योतिंश सत्पाणि त्रिशोत्रमादीन् शृण्वन् सुभद्राणि रथाङ्गपाणि जन्मानि कर्माणि च यानि लोके ईदानि नामानि तदत्तकानि गायन् विलज्जो विचरत् असङ्गः एवं व्रतः स्वप्रियनाम कीर्त्या जादान् राहोत्र चित्त उच्चैः असत्यदो रौदिकायति उन्मादवन् नृत्यति लोकपाह्यः कं वायुमक्तिम शरणं महिं च ज्योतिंशे सत्पाणि दिशो त्रिमादीन् सरित् समुद्रं च हरे शरीरं यत्किञ्चित् भूतं प्रणमेतनन्यः भक्ति परेश अनुभवो विरक्तिरन्यत्र चैष त्रिक एककालः प्रपद्यमानस्य यथास्नद स्योस्तुष्टिः पुष्टिः शतवायु अणुकासम् इत्यचिताङ्ग्रिं वजद अनुवृत्तः भक्ति विरक्ति भगवत् प्रबोधः भवन्ति वहि भागवतस्य राज्यंस्तत परम शान्तिमुपैति साक्षात् आजुवाच अथ भागवतं ब्रूत यद्धर्म यातृशो नाम यथाचरति यत्ब्रूते ये लिङ्गर् भगवत्प्रियः हरिर्वाच सर्वबोधेषु य पश्यत् भगवत् भावमात्मनः बोधनः भगवत्या आत्मन्येष भागवतोत्तमः ये स्पर्हे तदधीनेषु बालिशेषु सत्येषु च प्रेम मैत्री कृपोपेक्षा यः करोति स मध्यमः आचार्यं यः हरिः भोजं यः सत्येखते तद्भक्तेषु न तद्भक्तेषु चान्येषु स भक्तः प्राकृतः स्मृतः गृहीत्वा अभीन्द्रियै अर्थान् यो न तेष्टिन्न हृष्यति विष्णुर्मायामिदं पश्यन् स वै भागवतोत्तमः देहेन्द्रिय प्राण मनोदियं यो जन्माप्ययक्षुद्भय दशगृच्छैः संसारधर्मे अविमुह्यमानः स्मृत्य हरिर्भागवत प्रधानः न कामकर्मपेचानं यस्य चेतसे सम्भवः वासुदेवैकनलिः स वै भागवतोत्तमः न यस्य जन्मकर्माभ्यां न वर्णाश्रमजातिभिः सर्जते अस्मिन् अहं भावो देह वै स हरिप्रियः न यस्य स्वपर इति वित्तेष्वात्मनि भाविदा सर्वबोध समसन्तः स वै भागवतोत्तमः त्रिभुवन विभव हेतवे अप्यकुण्डं स्मृतिर् अजितात्म सुरादिभिर्विमृग्यात् न चलति भगवत् पदारविन्द लवनिमेष अर्थमपि यः स वैष्णवाक्रियः भगवत् पदारविन्द लवनिमेष अर्थम अभी यह स वैष्णवाक्रियः न चलति भगवत् पदारविन्दल लवनिमेष अर्थम अभी यह स वैष्णवाक्रियः भगवत उर्विक्रमांग्री शाखा नगमणि चंद्रिकया निरस्ततावे यदि कथम उपसेदतां पुनः स प्रभवति चंद्र युवोदिते अर्कतापः विसृजति हृदयं न यस्य साक्षात् हरिरवसाभिहितो अप्यघोगनाशः प्रणयरसनः तथाङ्घ्रिपद्मः स भवति भागवत प्रधान उक्तः श्रीहरे नमः श्री नमः गोपिकाचरणस्मरणं गोविन्द गोविन्द अथ तृतीय अध्यायः राजवाच परस्य विष्णुर्यस्य मायनामपि मोहिनीमे मायं वेदितुमिच्छामहो भगवन्तः ब्रुवन्तनः प्राणतृप्तेर्जुषन्
यश्वत्वचः हरिकथामृतम् संसारदावनस्तप्तः मत्यस्तत्तावभेषजम् अंतरिक्षवाच जयप्रबोधाने बोधात्मः महाबोधिर्महाभुजः ससज्जोच्चावचान् यात्य स्वमात्रात्म प्रसिद्धये ससज्जोच्चावचान् यात्यः स्वमात्रात्म प्रसिद्धये एवं षष्ठानि बोधानि प्रविष्टः पंचतादिभिः एकथा तशत आत्मानं विभजत् जुषते गुणान् गुणान् स पंचाणः आत्मप्रत्योदितैः प्रभुः मन्यमाण इदं सृष्टम् आत्मानमिह सज्जते कर्माणि कर्मभिः कुर्वन् स निमित्तानि देहवृत्ते तत् कर्मफलं गृह्णन् प्रमदीः सुखेदरम् इत्थं कर्म गतिर्गच्छन् बहवत्र वहाः पुमान् अबोधसंप्लवान् सर्व प्रलयौ अश्नुदे अवसः तादुपप्लव आसन्नेः व्यक्तम द्रव्य गुणात्मकम् अनादिनिरः कालः ह्यव्यक्तया अवगच्छति साधवर्षः क्षणवृत्तिदृष्टिर्भविष्यत् उल्पणा भुवि तत्कालो उपचिदोष्णार्को लोकं श्रेण प्रतिविश्यति पातालतलम् आरभ्य संघर्षणं मुखानलः दहन्वत्वसिकोः विपर्षक वर्तते वायुनिरिः सामर्थकः मेघपटः वर्षति स्म सदं समः दारापि अस्ति हस्ताभिर्लीयते सरले विराटे तदः विराजमुत्सृजः वैराजः पुरुषोत्तमः अव्यक्तं विशते सूक्ष्मं निरिन्तन इवानलः वायन हृदगंता बहु सरलत्वाय कल्पदे शरणम तत्रदरसम ज्योतिष्वायो उपकल्पदे तदरूपं तु तमसा वायुः ज्योतिः प्रलीयते हृदस्पर्शम् अवकाशनः वायुर्नभसि लीयते कालात्मनः हृदगुणमनवः आत्मनि लीयते इन्द्रियाणि मनोबुद्धिः सकवैकारिके नृप प्रविशन्ते ह्यहङ्कारम स्वगुणैरहमात्मनि येषा माया पक्वतः सर्गस्थित्यन्तकारिणी त्रिवर्णा वर्णितास्माभिः किं भूयः शोधमिच्छसि त्रिवर्ण वर्णितास्माभिः किं भूयः शोधमिच्छसि राजवाच यदेदाम् ऐश्वर्यं रामायण दुस्तरम् अकृतात्मभिः तरं त्यजः स्तोलधियो महर्षिः इदमुच्यताम् प्रवृत्तमुवाच कर्मन् आरभमाणानां दुःखहते सुखाय च पश्यत् पाहविकप्रभार्यासं विदिने चारणम व्रणाम नित्यार्तितेन यत्तनः दुर्लभेन आत्ममृत्युना गृहापत्याप्त वसुभिः का प्रीतिः साधितैश्चलैः एवं लोकं परं विद्यन् अस्परम कर्म निर्मितम सदुल्यादिशयत्पंसम् अतः मण्डलवर्तिनाम तस्मात् गुरुं प्रपत्य अतः जिज्ञासु शय उत्तमम शाब्दे परे च निष्णादम ब्रह्मन् समाश्रयं तत्र बाहुवदान धर्मान् शिक्षयते पूर्वात्मदैवतः अमाययानुवृत्त्यः यस्तुष्येत् आत्मदो हरिः सर्वतो मनसो असङ्गमादौ संगम च साधुषु दया मैत्रं शस्त्रं च बोधे सत्ता यदोचितं शौचं तपस्तितिक्षं च मौनं स्वाध्यायं मार्जवं ब्रह्मचर्यम् अहिंसा च समत्वं तन्तसंख्ययोः सर्वत्र आत्मेश्वरान् वीक्षवम् सर्वत्र आत्मेश्वरान् भिक्षां कैवल्यम् अनिकेततां विवेक्तचेरवसनं सन्तोषं येन केनचित् सत्तं बाहुवदे शास्त्रे अनिन्तामन्यत्र चाभिः मौनवाक्य कर्मदण्डं च सत्यम समतमापि श्रवणं कीर्तनं ध्यानं हरिरद्भुतकर्मणः जन्म कर्म गुणानां च तदत्तः अखिलचेष्टितम् इष्टं तत्त्वं तपो जप्तं व्रतं यच्छात् पुनः प्रियं तारान् सदान गृहान् प्राणान् यत्परस्मै निवेदनम् एवं कृष्णात्मनादेशु मनुष्यश्च सौहृदम् परिचर्यां चोपयतः महत्सु दृश्यसाधातुषु परस्परान् कथनं पावनं भगवत्यशः
मिदो रतिर्मिदस्तष्टिर् निवृत्तिर्मिद आत्मनः स्मरन्तः स्मारयन्तश्च विदो अवोग हरम सारिम भक्त संचात्या भक्त्यः विप्रत्युल्पलगाम तनुम क्वचित् रुदन्त्ये उच्यत चिन्तया क्वचित् हसन्ति क्वचित् रुदन्त्याच्युत अच्युत चिन्तया क्वचित् हसन्ति दन्तन्ते वदन्त्यालौकिकाः रुदन्त्यन्ति गायन्त्यानुशीलयन्त्यजम् भवन्ति दुष्टं फलमेत्य निर्वृतः यदि बाहवदान धर्माण शिक्षण भक्त्या तदुत्तयां नारायण पद मायाम् अंजस्तरदे दुस्तराम राजवाच नारायण अभिधानस्य ब्राह्मणः परमात्मनः निष्ठामर्हत न वक्तुं येयं हि ब्रह्मवित्तमाः पिप्पलायन उवाच स्थित्युद्भव प्रलये हेदुरस्य यत् स्वप्नजाकर सुषुप्तिषु सत्बहिश्च देहेन्द्रियासु हृदयानि चरन्ति येन सञ्जीवितानि तदवे हि परं नरेन्द्रम् नैदन्मनो विशतिभाकुत चक्षुरात्मः प्राणेन्द्रियाणि च यदा अनिलम् अर्चिष स्वाहा सप्तविः बोधक निषेधतया आत्ममूलम् अर्थोक्तमाह यतृतेन निषेधसिद्धः सत्त्वरजस्तमेधिः त्रिवृत्त एकमादौ श्रोत्रमहन् अहमिति प्रवदन्ते जीवम् ज्ञानक्रियात् पररूपदयोरुशक्ति ब्रह्मैव बाधिः सदसश्च दयो परं यत् नात्मचतान न वरिष्यति नैदते असौ न क्षीयते सपणवित् व्यभिचारिणां हि सर्वत्र सस्वत् अणवाय उपलब्धिमात्रं प्राणो यतेन्द्रियबलेन विकल्पितं सत् आन्द्रेषु व्यपेषु तरुषु अवनिश्चितेषु प्राणो हि जीवम् उपदापति तत्र सन्ने यदेन्द्रियगणे अहमी च प्रसुप्ते कूटस्थ आशयं हृदे तदनुस्मृतिर्नः यर्ह्यब्जनाभचरणैषण योर्भक्त्या छेदो मलानि विदमेत् गुणकर्मचानि तस्मिन् विशत् उपलभ्येत आत्मतत्त्वं साक्षात् यदा अमृतृषो सवितृप्रकाशः राजवाच कर्मयोगं वदतः नः पुरुषो येन संस्कृतः विदुयेहासु कर्माणि नैष्कर्म्यं विन्दते परम एवं प्रश्नं ऋषिणं पूर्वम् अपृच्छम् पितुरन्तिके नाब्रुवन् ब्रह्मणः पुत्रस्तत्र कारणमुच्यताम् आविर्होत्र उवाच कर्म अकर्म विकर्मेति वेदवादो न लौकिकः वेदस्य च स्फलात्मत्वात् तत्र मुह्यन्ते सूरयः च स्फलात्मत्वात् तत्र मुह्यन्ते सूरयः परोक्षवादो वेदो अयं बालानाम् अनुशासनं कर्ममोक्षाय कर्मणि विदत्त शगतं यथा आचरति यस्तु वेदोक्तं स्वयमज्ञो अर्जितेन्द्रियः विकर्मणः ख्यातर्मेणः मृत्युर्मृत्युम् उवैति सः वेदोक्तमेव कुर्बाणः नित्सङ्गो अर्पितम् ईश्वरे ऐष्कर्म्यं लभते सत्यं रोचनात्मं फलश्रुतिः य आस हृदयकन्दमे निर्जिहीषु परात्मनः विधिनोपचरेत् देवं तत्रोक्तेन च केशवम् विधिनोपचरेत् देवं तन्द्रोक्तेन च केशवम् प्राप्तानुग्रह आचार्यात् देवः सन्दर्शितागमः महापुरुषमप्यच्छन् मूर्त्या अभिमदया आत्मनः महापुरुषम् अप्यच्छन् मूर्त्या अभिमदया आत्मनः शुचिः सम्मुखमासीनः प्राणसंयमनादिभिः पिण्डमिशोत्यं संन्यासकृतरक्षोः अर्चयत् हरिम् पिण्डमिशोत्य संन्यासकृतरक्षो अर्चयत् हरिम् आच्छादौ हृदयचाभिः यथा लप्तोपचारकैः द्रव्यक्षित्य आत्मलिङ्गानि निष्पद्य प्रोक्ष्य चासनं पाद्यादीन् उपकल्प्यात् सन्निधाप्य समाहितः हृदादिभिः हृदन्यासो मूलमन्त्रेण चार्चयत् साङ्गोपाङ्गं सभाशतं तं मूर्तिं स्वमन्त्रतः पात्यार्घ्य आचमनीयाद्यैः स्नानवासो विभूषणैः कन्दमाल्याक्षतस्रग्भिर्धूपदीपोपहार्घैः साङ्गं सम्प्रोच्य विधिवत् सवैः स्तुतः नमेत् हरिम् कन्दमाल्याक्षतस्रग्भिर्धूपदीपोपहार्घैः साङ्गं सम्प्रोच्य विधिवत् स्तवैः स्तुत्वा नमेत् हरिम् आत्मानं तन्मयं ध्यायेन मूर्तिं सम्भोजयत् हरेः शेषमादाय सरसि स्वदाम्यो उद्वास्य सत्कृतम् स्वदाम्नि उद्वास्य सत्कृतम् एवम् अग्न्यार्कद्वयादौ आदितौ हृदये च यः यदिति स्मरं
आत्मानम् आचरान् मुच्यते हे सः। श्री आदि नमः शरण शरण गोपिका जपन स्मरण गोविंद गोविंद। अथ चतुर्थ अध्यायः। राजवाच यानि यानि हे कर्मणि यैः स्वच्छन्द जन्मभे चये करोति कर्ता ह वा हरिस्थाने ब्रुवन्तनः। त्रिमिलवाच य वा अनन्तस्य गुणान् अनन्तान् अनुक्रमेष्य न सहदो बालबुद्धिः रजंसि भूमिर्कणयत् कथञ्चित् कालेन नैवायिकल शक्तिवताम्नः उदर्यतः पञ्चभिरात्मसृष्टिः पुरं विराजं विरचय्य तस्मिन् स्वां च नविष्टः पुरुषाभिधानम् अवाप नारायण आदिदेवः। यत्कायेष भवनत्रय सन्निवेशो यस्येन्द्रियस्तदनुप्रदम् उभयेन्द्रियाणि ज्ञानं स्वतः स्वसनतो बलमोजैः सत्त्वादिभिः स्थितिलयोद्भव आदिकर्ता। आदौ अवच्छदत्रति रजसास्य सर्गः विष्णुः स्थितः कृतपतिर् तुज धर्मसेतुः श्रोत्राप्ययाय तमसा पुरुषस्य आद्यम् एतद्भव स्थितिलयाः सततं प्रजासु। धर्मस्य दक्षदुहितर्यजनिष्ठ मूर्त्यां नारायण नर ऋषिवर्गः प्रशान्तः नैष्कर्म्य लक्षणमुवाच चचार कर्मः यात्याभिता चास्त ऋषिवर्य निषेविताङ्गृः इन्द्र विशङ्क्य ममताम जकुक्षति इति कामन्ययुक्त सगणं स बदर्युवाक्यम्। तत्वाप्सरो गणवसन्त सुमन्तवादे स्त्रीप्रेक्षणो शिविर् अविद्यत् अदन्महिज्ञः वेक्षाय सकृतम् अक्रमम् आदिदेवः प्राह प्रहस्यं कद विस्मय यजमानान् माभीष्ट मदनमारुत देवपत्पः कृष्णीद न बलिम् अशून्यमिमम् उरुत्वम् एतं ब्रुवत्यभयदे नरदेवदेवः सबृढ नम्र शिरसः सकृणं तमोचुः नैदत्यवः त्वयि परे अविकृते विचित्रं स्वरामधीरं निखरानद पादपत्ने त्वां सेवदाम सुरकृतः बहवो अन्तरायः सौको विलङ्क्य परमं व्रजतां पदन्ते नान्यस्य बर्हिषि बलिन तदतः स्वभाकान् तत्ते पदं त्वम् अविदा यदि विघ्नमूर्तिः श्रुतत्रिकाल गुणमारद जह्य शैष्ण्यान् अस्मानपार जलदीन् अदितीर्य केचित् होदसि यान्ति विबलस्य वसं पदे गोर् मज्जन्ति दुश्चरदवश्च वृद्धोत्सृजन्ति इति प्रकृतं देशं निःश्रयोः आत्यात्मदर्शनाः। दर्शयामास शुश्रूषाम स्वच्छतः कुर्वतीर्विभुः देवला अनुचरः दृष्टः श्रेयः श्रीरिव रूपिणः गन्धर्वः मुमुहुस्दासां रूपोदार्य हदश्रियः दानः देवदेवेश प्रणदान प्रसन्निव असं एकतमां वृन्त्वं सवर्णम स्वर्गभूषणम् ओमित्यादेशम् आदाय न प्रथम सर्वन्तिनः ऊर्वशीम् अप्सरः श्रेष्ठं पुरस्कृत्य दीपं ययुः इन्द्रायाणं य सदसि शृण्वतां त्रिदिगौकसाम ओच नारायण बलं तत्र सह विस्मितः हंसस्वरूप्य अवदतच्युत आत्मयोगं तत्र कुमारवृषभः भगवान् पिता नः विष्णुशिवाय जगतां कलयापतिर्न स्तेनाकृत मधुपिता श्रुतयो कयास्ये उक्ताप्ययः मधुरिलौषधयश्च मात्स्ये क्रोडे हदो दिज उत्तरताम्बस क्ष्माम कौर्महे क्षुद्रतो अत्र अमृतोन्मतने स्वपृष्ठे ग्राहत प्रपन्नम् युवराजम् अमुञ्चतात्तं संस्थं वदो अप्तिपतितान् श्रमणान् ऋषिंश्च चक्रं च वृत्रवदस्तमसि चक्रं च वृत्रवदतस्तमसि प्रविष्टम् देवस्त्रियो असुरगृहे प्रहिता अनतः जग्नेः असुरेन्द्रम् अभयाय सदां ऋषिं मे देवासुरे युधि च दैत्यपदिन् सुरात्ते हत्वान्तरेषु भुवनं यदतात् कलाभिः बोधपादवामन इमाम् आहरत् बले क्ष्मां
यास्न्याञ्चलेन समदत्त अदिदे सुतेभ्यः क्षत्रियम् अकदः कामचन त्रिसप्तकृत्वः रामस्तु हैहे कुलाप्यय बार्कवाग्निः सप्तिं भवन्तं दशवक्त्रमहन् सलङ्गं सीतापतिर्जयति लोकमलग्नकीर्तिः सीतापतिर्जयति लोकमलग्नकीर्तिः भूमिर्भरा बदरणा भूमे भरौ अवतरणाय यदस्वजन्म भूमिर्भरावतरणाय यदस्वजन्म जात करिष्यति सुरैरवि दुष्कराणि पादैर्विमोहयति व्यक्तकृत अदतर्कान् श्रोत्रं खलु श्रीभुजो न्यहनिष्यन्ते एवं विधानि कर्माणि जन्मानि च जगत्पतेः भूरिणि भूरि यशसो वर्णितानि महाभुज श्री हरे नमः श्री नमः गोविंदा जगन्नाथ गोविंदा गोविंदा आत्मपंचमाध्यायः राजवाच भगवन्तं हरिं प्रायः न भजन्त्य आत्मपित्तमः दशम असन्तकामानां का अष्टाभिजिदात्मनां वचमसोवाच मुखबाहोरुपादेभ्यः पुरुषस्याश्रमे हि सः सत्परजक्तिरे वर्णः गुणैर्विप्रादैः पृथक् एषं पुरुषं साक्षात् आत्मप्रभुवम् ईश्वरं न भजन्त अवजानन्ते स्थानात् पृष्ठाः पदन्त्यतः दूरे हरिगदा केचित् दूरे चाचित् कीर्तनः श्रियसूत्रादियश्चैव दे अनुगम्य भवतृषां विप्रराजन्यवैश्योः च हरिः प्राप्तः पदान्तिगम शोधनः जन्मनाथाभिः मुह्यन्त्याम्नायवादिनः कर्मण्यहो विदः स्तब्धा मूर्खा पंडितमानः वदन्ति चाडुकानुमूढः अयामात्या गिरोत्सुकाः रजसा घोरसङ्कल्पः कामुकः अहिमन्यवः ताम्बिकामानः पापः विहसन्त्यच्युतप्रियान् वदन्ति ते अन्योन्यो वासितस्त्रयो गृहेषु वैदन्यपरेषु चाशुषः यजन् चतुष्टान् अभिधान् अदक्षिणो यजन्त्यसृष्टान् विधान दक्षिणम् प्रत्यय परं क्रान्ति पशुनतत्पितः श्रिया विभूत्या अभिचयेन विचयः त्यागेन रूपेण बलेन कर्मणा जातस्मयनान्तदीयः सहेश्वरान् सदः अवमन्यन्ति हरिप्रियान् खलाः सर्वेषु सस्वत् धनुप्रत् स्व अवस्थितं यदा कामात्मानम् आविष्टमीश्वरं वेदोपगीतं चलः शृण्वतः अकुता मनोरथनं प्रवदन्ति वर्तयः लोके व्यवायामिषं मत्यसेवा लोके व्यवायामिषमत्यसेवा नित्यास्तु जन्तुर्न हि तत्र चोदना व्यवस्थितेषु विवाह यज्ञ सुराग्रहि आसु निवृत्तिरिष्टा धर्म च धर्मैकफलं यतो वैः ज्ञानं स विज्ञानम् अनुप्रशान्ति गृहेषु युज्यन्ति कलेवरस्य मृत्युं न पश्यन्ति दुरन्तवीर्यं यत् घ्राणपक्षो विहितः सुरायास्तदा वसुरालबनं न हिंसा एवं व्यवायः प्रजया न सत्यः इमं विशुद्धं न विदुः स्वधर्मम् एत्वानेवं विदो असन्तः स्तब्धः सदभिमानिनः पशुं दृश्यन्ते सप्तः प्रत्यः खादन्ति ते चेतान् दृश्यन्त परः यशस्वात्मानं फलिमेश्वरं मृतके सानुपन्त अस्मिन् बद्धस्नेहः वदन्त्यतः ये कैवल्यम् असम्प्राप्ता ये चादितराश्च मूढदान् त्रैवर्गिकाः शक्षणिका आत्मानं खादयन्ति ते येद् आत्महनो असन्तः अज्ञानः ज्ञानवाणिनः सेदन्ति अकृतकृत्याद्वै कालत्वस्तमनोरथः यत्त्वात्यायास रचिता प्रधापत्य सुहृत्श्रयः तम विशन्ति अनिच्छन्तो वासुदेव पराङ्मुखः राजवाच कस्मिन् काले स भगवान् किं पत्नः कीदृशो द्रविः नाम नवाक्येन विदिनः भुज्यते तर्होच्यताम् हरभार्जुनवाच कृतं त्रेदत्वापरं च कलिरित्येष केशवः नानावर्णाविदाकारो नानैव विधिनिज्यते कृते शुक्ल सदुर्बाहुर्जडिलः वल्गलाम्बरः कृष्णार्जुन उभवीताक्षान् विप्रत दण्डकमण्डलेन मनुष्यास्तु तथा सन्ता निर्वैरः सुवर्धसमाः रचन्ति तपसा देवं समेन च तमेन च हंस सुवर्णो वैकुण्ठो धर्मो योगेश्वरो अमलः ईश्वरः पुरुषः व्यक्तः परमात्मेति गीयते त्रयदायं रक्तवर्णो असुभ चतुर्बाहु स्त्री मेखलः
ईश्वर पुरुष व्यक्त परमात्मे गीयते त्रेदयं रक्तवर्ण असव चतुर्बाहुस्त्री मेघलः हिरण्यकशस्त्रयात्मा शुक सुवा शुक सुवात शुक शुक सुवाच उपलक्षण तम ततः मर्जात एवं सर्वदेवमयं हरिम रजन्ति विद्या त्रय्या धर्मिष्ठः ब्रह्मवादिनः विष्णुव्यक्तः प्रश्नकल्पः सर्वदेव उरुक्रमः वृषाकविर् जयन्तश्च उरुगायः यदीर्यते तावरे भगवन्श्यामः वेदवासा जुजायुधः श्रीवत्सादिभिर् अङ्गैश्च लक्षण उपलक्षतः तं ततः पुरुषं मत्यः महाराजोपलक्षणं यजन्ति वेदतन्त्राप्यां परम जिज्ञासवो नमस्ते वासुदेवाय नमः संकर्षणाय च प्रत्युम्नाय अनिरुद्धाय तुभ्यं भगवते नमः नारायणाय ऋषिय पुरुषाय महात्मने विश्वेश्वराय विश्वाय सर्वभूतात्मने नमः यदि द्वापरभूर्भिः स्तुवन्ते जगदीश्वरं नानातन्त्र विदारणः कलापि यदा शृणु कृष्णवर्णं तृषा कृष्णं साङ्गोपाङ्गास्त्रपार्षदं यज्ञ हि सङ्कीर्तनप्राये यजन्ति हि सुमेधसः राम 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 कृष्णवर्णं तृषा कृष्णं साङ्गोपाङ्गास्त्रपार्षदं यज्ञ हि सङ्कीर्तनप्राये यजन्ति हि सुमेधसः कृष्णवर्णं तृषा कृष्णं साङ्गोपाङ्गास्त्रपार्षदं यज्ञ हि सङ्कीर्तनप्राये यजन्ति हि सुमेधसः गोविंद नाम संकीर्तनम गोविंद गोविंद राम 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 ध्येयं सदा परिभवक्ष्णम् अभीष्टदोहं तीर्थास्पदं शिवविरिञ्चिनुदं शरण्यं प्रत्यातिहं प्रणतपाल भवाप्तिबोधं वन्दे महापुरुषदे चरणारविन्दं त्यक्त्वा सुदुश्चज सुरेप्सितं राज्यलक्ष्मीं त्यक्त्वा सुदुश्चज सुरेप्सित राज्यलक्ष्मीं धर्मिष्ठ आर्यवचसा यतः तरण्यं मायामृगं धैर्यं यप्सितम् अन्वतावत् वन्दे महापुरुषदे चरणारविन्दं ध्येयं सदा परिभवक्ष्णम् अभीष्टदोहं तीर्थास्पदं शिवविरिञ्चिनुदं शरण्यं भृत्यातिहं प्रणतपाल भवाप्तिबोधं वन्दे महापुरुषदे चरणारविन्दं त्यक्त्वा सुदस्त्यज सुरेप्सित राजलक्ष्मीं धर्मिष्ठ आर्यवचसा यतः तारण्यं मायामृगं धैर्यं यप्सितम् अन्वतावत् वन्दे महापुरुषदे चरणारविन्दं एवं युगानुरूपाप्यं भगवान् युगवर्तिभिः मणिर्यज्यते राजन श्रेयसाम् ईश्वरो हरिः कलिं सभाजयन्त्याद्य गुणज्ञः सारभागिनः यत्र संकीर्तने नैव सर्वः स्वात्तो अभिलप्यते न ह्यत परमो लाभते ह्यन्नं प्राप्यतामिह यदा विन्तेत परमं शान्तं नश्यति संसुतिः कृता दृशु प्रजा राजन कला विच्छन्ति सम्भवं खलु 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 भविष्यन्ति नारायण परायणः क्वचिन् महाराजः द्रविडश्च भूरिशः ताम्रवर्णे नदी यत्र कृतमाला पयस्विनी कावेरी च महापुण्य प्रदिशिच्च महानदी ये पिबन्ति जलं दासं मनुजस्वर प्रायो भक्ता भगवती वासुदेव अमलाशयः प्रायो भक्ता भगवती वासुदेव अमलाशयः देवस्य बोधाप्तदृढां पितॄणां न किङ्करणाय वृणेच्च राजन् सर्वात् प्रणय शरणं शरण्यं पदमोहन्त परिहत्य कर्तम् स्वपादमूलभजतः प्रियस्य त्यक्तान्यभावस्य हरिपरेशः विकर्म यच्छत्परितमं कथञ्चित् प्रणयति सर्वं हृदि सन्निविष्टः आदव च धर्मं भागवतानित्यं स्वत्पादः मिथिलेश्वरः जायन्त यन् मणिन्प्रीतः स्वोपाध्यायो क्षभोजयत् अद अन्ततद्रहे सिद्धः सर्वलोकस्य पश्यतः राजः धर्मानुवादिष्टन् अभाव परमं गतिं त्वम् अप्येतन् महाभाग धर्मं भागवतान् श्रुतान् आस्तिदशक्तया युक्तः नित्सङ्गः यास्यसे परम यवयो खलु तम्बत्यर यशसा पूरितं जगत् गोत्रताम् अहमत् यत्पां भगवान् ईश्वरो हरिः दर्शनालिङ्गे नालाभिः शयनासन भोजनैः आत्मवान् भावितः कृष्णे पुत्रस्नेहं प्रकुर्वधोः वैरण यमद्रपदः शिशुपाल बौण्ड सार्वातिको गति विलास विलोकनात्यैः ध्यायन्त आकृतदीयः शयनासनावधौ तत्साम्यमाभुर् अणुरक्तदीयं पुनः किं महाभत्य बुद्धिमकृताः कृष्णे सर्वात्मनेश्वरे माया मनुष्य भावेन कोडेश्वर्य परे अव्ययः भूपारा असुरं राजन्य हन्तवे गुप्तये सदाम अवतीर्णस्य भूपारा असुर राजन्य हन्तवे गुप्तये सदाम अवतीर्णस्य निवृत्त्यै रसो लोके विदन्यते श्रीशुवाच एतच्छ्रुत्वा महाभागः वासुदेव आदिविस्मितः देवगिच्च महाभागः जगदुर्मोहमात्मनः इतिहासमिमं पुण्यं धारयति यः समाहितः स विदुयेह समलं ब्रह्मभूयाय कल्पते श्री हरि नमः सर्वेश्वरी नमः गोविंद गोविंद
अष्टाध्यायः श्रीशुवाच आद ब्रह्म आत्मजय देवहि ब्रजे से आवृतो अप्यघात भवश्च बोधभव्यशो ययोः बोधकरणकृतः आद ब्रह्म आत्मजय देवहि ब्रजे से आवृतो अप्यघात भवश्च बोधभव्यशो ययो बोधकरणकृतः इन्द्रो मरुतिर्भगवान् आदित्याः वसुवः अस्मिन् प्रभुः अंकिरसोरुत्रः विश्वे सत्याश्च देवतः गन्धर्वाप्सरसो नागः सिद्धचारण गुह्यकाः ऋषयः पितरश्चैव स विद्याधरगिन्नरः द्वारकां वपुसञ्चक्मुः सर्वे कृष्णचतुर्क्षवः वपुषा येन भगवान् नरलोकमनोरमः यशो विधिनलोकेशो सर्वलोकमनावहं तस्यां विप्राचमाणायां संवृत्तायां महत्तिभिः वशुक्षदा वितृप्ताक्षः कृष्णम् अद्भुतदर्शनं स्वर्गोद्यानो उभगैर् माल्यश्चादयन्तो यदुत्तमं गीर्भिक्षेत्रपदात्ताभिस् दुष्टवर जगदीश्वरम देववचो अतस्पदेनादस्पदारविन्दं वृत्तेन्द्रिय प्राण मनोवचोभिः यचिन्त्यते अन्तर्हृदि भावयुक्तैः मुमुक्षुभिः कर्ममयोरुपाशात् तन्मायः त्रिगुणया आत्मनिः त्रिभाव्यं व्यक्तं सुजस्यावसि लुम्पसि तद्गुणस्तः नैदर्भवान् अजित कर्मभिरज्यते पै यत् स्वे सुखे आभ्यवहिते अभिरदो अणवत्यः शत्रुनृणं नदो तदे तनदु तदे नदु तदेत्य दुराशयानम् इत्याशुदात्ययनं दानतप क्रियाभिः सत्तात्मनां वृषभ ये ते यशसि प्रवृत्तश्चक्षुतया श्रवणसम्प्रतया यथा स्यात् स्यान्नदवाङ्घ्रि अशुभासो यदुमकेतुः क्षेमाययोः मुनिर्वे अत्र हृदो यदोक्यमानः यः सात्वये समविभूतयः आत्मगद्भिर्व्यूहे अर्चित समनसः स्वरदिक्रमाय यचिन्त्यते प्रयदबाणिभिर् अत्पराक्नौ त्रयः निरुक्तं विदिनेश हविर्गृहीत्वा अध्यात्मयोगवदयोगिभिर् आत्ममायाम जिज्ञासुभिः परमबाहवदैः परिष्टः पर्युष्टया दभविभः वनमाल योग मनमाल येयम संस्वर्तिनी भगवतिः प्रतिपत्निवत्श्रीः य सुप्रणीतम् अमुयार्हनम् आददन्नो मुयत शताङ्ग्रि अशुभासय धूमकेतुः केतुस्त्रिविक्रम यदस्त्री पदाघो यस्ते भयाभय करो असुरदेव चम्बोः स्वर्गाय साधुष कलेश्वतराय भूमन् पाद पुनाद भगवन् भजतामहं नः वस्योदघाप इव यस्य वशे भवन्तिः ब्रह्मातयस्तनुपुपृतो मृदुरात्यमानः कालस्य देहे प्रकृतिपुरुषयोः परस्यः तसं न स्तनोद शरणः पुरुषोत्तमस्य अस्यासि हेतु उदयस्थिति संयमाण अव्यक्तजीव महदामपि कालमाहो स्वयं त्रिनाभिर् अखिला विचये प्रवृत्तः कालो गभीरतय उत्तम पुरुषस्त्वं तत्तपमान समधिकं ययास्पवेद्यं तत्तः महान्तमिव गर्भम् अमोघवीर्यः स्वयं दयानुकतः सात्मनः पाण्डुघोषं हैमं ससज्ज बहिरावरणैरुवेदं ततस्तुषश्च जगतश्च भवान् अधीशो जन्मायुयोत् गुणविक्रियोपनीतान् आत्ताञ्जुषन् अभि ऋषिकपदेन लिप्तो येन स्वतः परिष्कृतादपि लिप्यति स्मायावलोक लवदर्शितभावहारि भूमण्डल रहितसौरथ मन्त्रसौण्डैः स्मायावलोक लवदर्शितभावहारि भूमण्डल प्रहित सौरथ मन्त्रसौण्डैः प्रत्यस्त षोडश सहर्षम् अनङ्गबाणिर् यस्येन्द्रियम् विमोदितं हरणेन विप्यः व्यव्यस्तवामृत कदोद वहास्त्री लोक्यः पादावने च सरितः समलानि हन्तुम् आंग्रिजम अंगसंगेन स्थितस्त्वयं सुषिशतस्त उपस्पृशन्ति वादरानिर्वाच इत्यभिष्टो यपिबुधे शेषे सदत्रिदिर् अर्हिम् अप्यभाषत गोविन्दं प्रणम्य अम्बरमाश्रितः ब्रह्मोवाच भूमिर्भारावताराय पुरः भिक्षाविद प्रभुः तम् अस्माभिर्
अशेषात्मं तदैव उपबाधितं धर्मस्य स्थापितः सत्सु सत्यसन्देशो वै त्वया कीर्ति च दक्षविक्षिप्तः सर्वलोकमलाभः अवदिशे यदुर्वंशं विप्रत् रूपमनुत्तमं कर्माणि उत्तमवृत्तानि हितायः जगतो अकृताः यानि ते चरितानीश मनुष्यः साधव कलहो षण्मन्तः कीर्तयन्तश्च तरिष्यन्त्यञ्जसा दमः यदुवंश अवतीर्णस्य भवतो पुरुषोत्तमः सरज्जतम् यदि यः पंचविंशाधिकं प्रभो नाथनहते अखिलातार देवकार्यावशेषितं कुलं च विप्रसापिनः नष्टप्रायम् अबोधितं तदस्पदाम परमं विशस्त यदि मन्यसे सोलहं लोकपालान्नः पाहि वैकुण्ठ किङ्करान् शिवहनुवाच अवधारितं येदन्मे यततः विभूतेश्वर कदं च कार्यमखिलं विमिर्भारो अवधारितः तदितं यादव कुलम वीर्य शौर्य श्रियोत्तम लोकं जकृक्षन् वृत्तमः केवलयेव महार्णवः यज्ञासं हृत्य तत्तानं यतनं विपुलं कुलं गदास्म्यनेन लोक उत्पेलेन विलङ्क्षति इदं विनाश आरतः कुलस्य त्यजसापतः यास्यामि पवनं ब्रह्मण एतदन्ते अवाणक शिशुवच इत्युक्तः लोकनाथः स्वयं बहु प्रणिपत्यतम सह देवगणैर्देवः स्वधाम समपत्यत अदतस्याम महोत्पादान् द्वारवत्यां समुद्यतान् वैलोक्य भगवानाः यद्वृत्तान् समागतान् श्री भगवान् वाच एतैः स महोत्पादः व्युत्तिष्ठन्तिः सर्वतः सापस्य न कुलस्यासीत् ब्राह्मणेभ्य दुरत्ययः न वास्तव्यम् एहास्माभिर् जिजीविषुभिर् आर्यकाः प्रभासं महत्पुण्यं यास्यामः अत्यैवमाचरं यत्र स्नात्वा दक्षसापत्रगृहीतः यक्ष्मणोडुराट् विमुक्तकिल्बिषात् सत्योपेजः पोयः खलोदयं वयं च तस्मिन् आपृत्यः दर्पयित्वा पितॄणस्वरान् भोजित्वोषिचो प्राणान् नानागुण वदान्तसा देशतारणे पात्रेषु सत्ययोक्ता वहन्ति वज्राणि तरिष्यामः दाने नवभिर्वार्णवं शिशुवाच एवं भगवता आदिष्टः यातवः कुलानन्तरः गत्वा कृतदीयस्तीर्थं स्यन्तनान् समयुयुजन् तन्निरीक्षोत्तवः राजन् श्रुत्वः बाहुदोदितं दृष्ट्वारिष्टानि वाराणिः नित्यं कृष्णमनुव्रतः विविक्तोपसंगम्य जगदां ईश्वरेश्वरं प्रणम्य सरसा पादः प्राञ्जलिस्तम् अभाषत उत्तवाच देवदेवेश वियोगेश पुण्यश्रवणकीर्तनः संहृत्यैदत् कुलं नदूनं नदोहं सन्त्यक्ष्यते भवान् विप्रसापं समत्तभिः प्रत्यहन्न यतीश्वरः नाहं तवाङ्घ्रि कमलं क्षणात्तमपि केशवः त्यक्तम समुत्सहे दादः स्फुतामयकमापि दव विक्रीडितम कृष्णर्जुनां परममङ्गलम कर्णवेयसमास्मत्यः त्यजत् अन्यस्पृहं जनः शय्यासनाडनस्तान् स्नान क्रीडा आसनादिषु कथं त्वं प्रियमात्मनं वयः भक्तस्त्यजेमहि त्वयोर्मुक्तश्रगन्धावासो अलङ्कारचर्चिताः उच्छिष्टभोजनः दासास्तव मायां जयेमहि त्वयोर्मुक्तश्रगन्धवासो अलङ्कारचर्चिताः उच्छिष्टभोजनो दासास्तव मायां जयेमहि पादरसनाय ऋषयः श्रमणः उत्पमन्तिनः ब्रह्माख्यं दामय्य यान्ति शान्तः सन्यासिनो अमलः अयं तिः महायोगिनः भ्रमन्तः कर्मपद्मसु तत्वार्तायां तरिष्यामस्तावगिर्दुस्तरं तमः। स्मरन्त कीर्तयन्तस्ते कृतानि गदितानि वे गदितानि च गत्युस्मितेक्षणस्पेलि यन्त्रलोक विडम्बनम शिशुवाच एवं विज्ञापितराजन भगवान् देवके सदः एकान्तिनम प्रियम भृत्यम उत्तमं समवर्षत श्री हरिनव शर्म गोपिकाजीवनस्मरणगोविन्द आद सप्तमोऽध्यायः श्री भगवानुवाच यदा तमाम महाभाग तच्चिकीर्षितमेव च एव मे ब्रह्मभुवो लोकपालः स्वस्वर्भावसं मे अभिकाङ्क्षिणः
मया निष्पादितं क्षत्रः देवकार्यमशशतः यदत्तम् अवतीर्णो अहम् अंशेन ब्रह्मणात्थितः कुलं च सावनिर्दग्धं नक्ष्यत्य अन्योन्यं विग्रहात् समत्रः सप्तमे अक्ष्णीयदां कुलं च प्लावयिष्यति यस्य वायं मया दग्धो लोकायं नष्टमङ्गलः भविष्यत्यचिरात् साधुः कलिनापि निराकृतः न वस्तव्यं त्वयि वेक मया त्यक्ते महीतलहे जनः आधर्मरुचिर्भत्र भविष्यति खलु युगे जनो अधर्मरुचिर्भत्र भविष्यति खलु युगे तंतु सर्वं परित्यज्य स्नेहं सुजनपन्तुषु मय्यावेश्य मनः सम्यक् समत्वक् विचरस्पगां यदिदं मनसा वाचः चक्षुष्यं श्रवणादिभिः न स्फरं गृह्यमाणं च वित्ति माया मनोमयम् माया मनोमयम् पुंसायुक्तस्य नानतः प्रमहस गुणदोषवक् कर्म अकर्म विकर्मेदिः गुणदोष दियो विदां तस्मात् युक्तेन्द्रियक्रामो युक्तचित्त इदं जगत् आत्मनिक्षस्य यदुदम् आत्मानं मयि अधीश्वरे ज्ञानविज्ञान संयुक्तः आत्मबोधः शरीरिणम् आत्मानुभव दुष्टात्मा आंध्राय विहन्यसे दोष बुद्ध्यो उपयादीतो विषेतान्न निवर्तते गुणबुद्ध्याच्च विहितं न करोति यदार्पकः सर्वबोधसुहृत्शान्तः ज्ञानविज्ञाननिश्चयः पश्यत् मदात्मकं विश्वं न विपद्येद वै पुनः श्रीशुगोवाच इत्यादिष्टभगवद्धा महाबाहवदो नृपः वत्तवः प्रणिपत्याः तत्त्वजिज्ञासुरच्युतम् उतवाच योगेश योग विन्यास योगात्मन योग संभवः निश्चयसाय मे प्रोक्तस्त्यागः संन्यास लक्षणः त्यागो अयम दुष्करो वमन कामानम ऋषियात्मभिः सुतरां सये सर्वात्मन् अभक्तिरिति मे मतिः सर्वात्मन् अभक्तिरिति मे मतिः सोऽहं ममाहमिति मूढमतिर्विगाढस्तन् मायया रक्षित आत्मने सानुबन्ते तत्त्वञ्जसा निकटितम भवतः यथाहं संसादयामि भगवन् अनुसादि वृत्त्यम सत्यसिद्धे स्वतः आत्मनः आत्मनो अन्यं भक्तारमीश विबुधेष्वपि नाडुचक्षे सर्वे विमोहितधियस्तव माययेमहे ब्रह्मादयस्तनुपृतो बहिरप्तभावः तस्मात् भवन्तम् अणवद्यमनन्तपारं सर्वज्ञमीश्वरम् अहुंड विभुंड दिष्ण्यम निर्विन्न धीरहमु भजनापि रक्तो नारायणं नरसगम शरणं प्रपद्ये शिवहणवाच प्रायण मनजा लोके लोकतत्त्वविचक्षणाः शिवहणवाच अरिमान राम राम श्रीभगवानुवाच प्रायण मनजा लोके लोकतत्त्वविचक्षणाः समुत्तरन्ति ह्यात्मानम् आत्मनैव अशुभाशयात् ह्यात्मानम् आत्मनैव अशुभाशयात् आत्मनो गुरुरात्मैव वर्षस्य विशेषतः यत् प्रत्यक्षानुमानाप्यं श्रेयो असु अणुविन्तते அருமையான 24 குருக்கள் அருமையான கத்தாத்திரையர் உபதேசம் எது மகாராஜனுக்கு ஃபர்ஸ்ட் கிளாஸா இருக்கும் ரொம்ப பிடிக்காது 11 ஸ்கந்தத்திலே இதான் ரொம்ப டாப் 24 குருக்கள் இந்த அத்தியாயம் யாரும் பேசக்கூடாது இருந்தாலும் சொல்லாம இருக்க முடியல பேசிட்டேன் அருமையான உபதேசம் குரு இல்லாதவங்களுக்கு இந்த இயற்கையே குருவாக இருக்கிறது தெய்வம் ஜகத்தே குரு पुरुषत्वचमां धीरः सांख्य योग विशारदः आविस्तरम प्रभास्यन्ते सर्वसत्योपब्रह्मिदम् एकत्रि चतुष्पाद बहुवादस्तदापतः प्रख्यसन्ति परसृष्टस्तासममे पौरुषे प्रियः अत्र मम मार्गयन्त्यर्थः युक्तः हेतुभिरीश्वरम् गृह्यमाणिर्गुणैर्लिङ्गैर् अक्राख्यम् अनुमानतः अदापुदाहरन्ति अत्राप्युदाहरन्ति इमं इतिहासं पुरातनम् अवधूतस्य संवादं यदुरमिततेजसः अवधूतं तिजं कश्चित् चलन्तम् अवधोपयम् कविनिरीक्षकर्तरणं यदुः पप्रच्छ धर्मवित् यदुर्वाच कुतः पुत्रेयं ब्रह्मन् आगतुः
स विशारदः यामासत्य भवान् लोकम् विद्वान् चरति बालवत् पायुः धर्मात् कामेश विवित्सायं च मानवः हेतुनैव समीहन्ते आयुषः यशस्श्रियः तं तु कल्पः कविर्दक्षः सर्वगो अमृतभाषणः न गत्तनेकसे किञ्चित् जडोन्मत्त यशाचवत् जनेषु दह्यमानेषु कामलोभदवाक्निनां न तप्तचक्षणमुक्तः गङ्गाम्बस्त इवत्पिबः तं हि नः पृच्छतां ब्रह्मन् आत्मन्यानन्तकारणम् ब्रह्मन् आत्मन्यानन्तकारणम् ब्रूहि स्पर्श विहीनस्य भवतः केवलात्मनः ब्रूहि स्पर्श विहीनस्य भवतः केवलात्मनः शुभणोच यदनैव महाबाहो ब्रह्मण्येन सुमेधसा पृष्ठसभाजितः प्राह स्पर्शयावणदं त्यजः रामोच सान्दमे गुरुवः राजन बहवो बुद्ध्युपासिताः यदा बुद्धिमुपादाय मुक्त आडामैः तान् शृणु पृथिवीः वायुराकाशम् आपो अग्निश्चन्द्रमा रविः अबोधः जगरः सिन्धुः पतङ्गो मधुकृतगजः मधुः हरिणो मेणः पिङ्गलः कुरुर अब्दगः कुमारः शरकृत् सर्व पूर्णनाभे सुवेशकृत् वेदमः गुरवः राजन् चतुर्विंशति आश्रिताः शिक्षावृत्तिभिर्वेदेषाम् अन्वशिक्षं इहात्मनः यदो यदन शिक्षामि यदा वा नाशात्मज तदा पुरुष व्यापनिबोध कथयामि ते उदर आक्रम्यमाणो अभिः धीरोः दैव वसानुकैः तत्वित्वान्नः तलन् मार्गात् अन्वशिक्षं शिथिलव्रतं सस्वत् परात् सर्वैः परात्यैकान्त संभवः साधु शिक्षेत भूपृत्तो नगशिष्य परात्पदां प्राणवृत्त्यैव सन्दृश्यन् मुनिर्नैवेन्द्रिय प्रियैः ज्ञानं यदा न नश्यतः न विहिद्यत वाङ्मनः विषयेषु आविशन् योगे नानाद्रव्येषु सर्वतः गुणदोष व्यपेतात्मा न विषच्चेत वायुवत् पात्वेष्विक देहेषु प्रविष्टस्तत् गुणाशयः गुणनः युज्यते योगे गन्धिर्वायुरिवात्मदृक् आदर्हितश्च स्थलजङ्गमेषु ब्रह्मत्वभावेन समन्वयेन व्यवच्छेदम् असङ्गमात्मनः मुनिर्नवस्त्वं वेदतस्य भावयेत् व्यवच्छेदम् असङ्गमात्मनः मुनिर्नवस्त्वं वेदतस्य भावयेत् तेज अवन्नमयेत् भाविर्मेघात्यैर्वायुनैरितैः न स्पृश्यते तपस्तत्तत् कालसृष्टिगुणैः सपवन् स्वच्छः प्रकृतिः स्तिक्तः माधुर्यस्तीर्थभूर्नृणां मुनिं प्रणत्यपां मित्रम् इक्षोभ स्पर्शकीर्तनैः तेजस्वी तपसादित्यः दुर्दशोदरवाचनः सर्वपक्षाभियुक्तात्मः नादत्ते मलमग्निवत् क्वचिच्छन्नः क्वचित् स्पष्टः उपास्य श्रेय इच्छतां भङ्क्ते सर्वत्र धातॄणां दहन् राहुत्तराशुभं स्वमायः सृष्टमिदं सरसल्लक्षणं विभुः प्रविष्टयेदेः तत्तत् स्वरूपो अग्निरिवैतसि विसर्गाद्यः श्मशानान्ताः भावा देहस्य नात्मनः कालानामिव चन्द्रस्य कालेन अव्यक्त वत्मना कालेन शिववेगेनः बोधनं प्रभुवाप्ययो नित्याभिन्नदृश्यतः आत्मनः अग्निर् यदार्चिषां पुनर्गुणानुपादित्यः यथा कालं विमुञ्चते न देशो युज्यते योगी गोविर्गा इव गोविधिः उत्तरेस्वेन वेदनः व्यक्तिस्थः इव तद्गतः रक्ष्यते स्थूलं मदिभिरात्मा चावस्थितो अर्कवत् नादिष्टः प्रसङ्गो वा कर्तव्यक्वापि केनचित् कुर्वन् विन्तेन सन्तापं खबोदैव दीनदेहे खबोद कश्चनारञ्जः कृतनीदो वनस्पतौ खबोत्यः पातिः सात्तमुवास कदिशत्समाः खबोदौ स्नेहगुणित हृदयौ गृहधर्मिणं दृष्ट्या अङ्गभङ्गेन वृत्तिं बुद्ध्या भवन्ततुः सयासनाडनस्तान वार्ताक्रीडासनादिषु सयासनाडनस्तान वार्ताक्रीडा आसनादिकं वेदने भूय शक्तव चेरदर्वणराज्येषु यं वाञ्छते सा राजस्य तर्पयन्त्य अनुकम्पिता तं समनयन्त कामं कृच्छेन अजितेन्द्रियः कावति प्रथमं कल्पं गृह्णति काल आगते अण्डणे सुषुभिः लीढे स्वपत्युः सन्निधौ सदौ सदि
सन्निधौ सति देशकाले यजायन्त रसितावयवा हरेः शक्तिविद्युर्विभाव्यापि कोमलाङ्गधनुर्हः प्रजः पुरुषदुः प्रीदः दम्पतिः पुत्रवत्सलौ शृण्वन्तौ क्वचितं तासम निर्वृतौ कलभाषितैः दासं पतत्रैः सुस्पर्शैः क्वचितिर्मुक्तचेष्टितैः तद्यद्गमिर् अधीनानां पितरवः मुदमावधुः स्नेहानवत् हृदयो अन्योन्यम् अष्टमाया विमोहितव दीनधियौ शिशुन् बुभूषदुः प्रजाः एकदा जग्मदस्तासम् अन्नार्थं तौ कुडिम्बिनौ परिदकारणेन तस्मिन् हत्तिनौ चेरदुश्चरं दृष्ट्वा तां लुप्तकः कश्चित् यतृच्छादो वनेश्वरः जगृहे जालमादित्य शरदः स्फालयान्तिके कबोदिच्च प्रजापोषे सदोत्सुको गदोः पोषणमादाय स्वनीलम् उपजग्मधुः कबोधिः स्वात्मजान् वीक्षः बालकान् जालसम्प्रदान् तानप्यदावत् क्रोशन्ति क्रोशदो प्रसदुःखिताः सासकृतस्नेहकुपिकुलिता तेन चित्ता अजमायया स्वयं चावत्यदर्शितः वत्तान् पश्यन्त्यपस्मदिः कबोधश्चात्मजान् वर्तनात्मनो अप्यधिकान् प्रियान् भार्यां चात्मसमामदेनः वरलाभादि दुःखितः अहो महे पश्यतापायम् अल्पपुण्यस्य दुर्मदेः अतृत्वस्य त्रैवर्गिका हदः अणुरूप अनुकूला च यस्यदिमे अधिदेवतः सुन्यः गृहे माम सन्त्यच्छ पुत्रः स्वर्यादि साधुभिः स्वहं सुन्यः गृहे तेन मृदतारो मृतप्रजः जिजे विषय किमत्तं वः पितरो दुःखजीवितः सं तदेवावृत चिद्भिर्मृत्युकस्तान् विशेषतः स्वयं च कपटः चक्षु पश्यन्नप्यबुधो अवदत् तं दत्त्वा लुप्तगत् कबोधं गृहमेति नम कबोदिञ्च सिद्धार्थः प्रयोगृहम् एवं कुटुम्ब्य शान्तात्मा पन्तरामः पदत्रिवत् पश्चान् कुटुम्बं कर्मणः सानुबन्धः अवसीदति य प्राप्य मानुषं लोकं मुक्तिद्वारम् अवावृतं बृहर्षु भगवत् शक्तस्तमारूढच्युतं विदुः शक्तस्तमारूढच्युतं विदुः श्री हरिनम शर्मः गोविका जीवनस्मरण गोविंद गोविंद अदाष्टमोऽध्यायः ब्राह्मणोवाच सुखमेन्द्रियं राजन स्वर्गे नरके एव च देहिनां यत् यथा दुःखं तस्मान्यच्छेद तद्बुधः क्रासं सुभ्रष्टं विरसम महान्तं स्तोकमेव वा यदृच्छैव अवदितं रसद् आचकरो अक्रियः सैदहानि वर्णे निराहार अनुभक्रमः यदि सो नोपनवेत् क्रासो महाहिरिवकृष्टवक् ओजसः बलयुतं तत् देहम् अकर्मगं शयनः वेदनेत्रश्च नेहदेन्द्रियवाणिभिः मुनिः प्रसन्नगम्भीरः दुर्विकाख्य दुरत्ययः अनन्तवारः हक्षुभ्यः स्तिमिदोधः इवार्णवः समृद्धगामो हीनवा नारायण परो मुनिः नोत्सर्पेद न शुष्येत सदिद्विजिव सागरः दुष्टः श्रियं देवमायां तद्भाविर्अजितेन्द्रियः प्रलोपितः पदत्यन्तः तमस्यग्नौ पदङ्गवत् योषिथिरण्यापरणाम्बरादि त्रिव्यश माया रसिदेषु मूढः प्रलोपितात्मा एवभोगबुद्ध्या पदङ्गमन्नश्यति नष्टदृष्टिः स्तोकं प्रसत् देहो वर्तेत यावदः गृहन् अहिंसान् आदिष्टेत् वृत्तिमादिकरिम मुनिः अणुभ्यश्च महत्भ्यश्च शास्त्रेभ्यः कुशलो नरः सर्वतः सारमादत्यात् पुष्पेभ्यैव षट्पथः सायन्तनं स्वस्तनं वाहन संरक्षणीत वीक्षितं पाणिपात्रो उदारमात्रो मक्षिकेव न सङ्गृही सायन्तनं स्वस्तनं वाहन संगृह्णीत चक्षुः मक्षिका इव संरक्षणन् सहदेन विलक्ष्यति अदावेवदं चक्षुर्नः स्पृशेत् दारिणीमपि सुषन्नकरेव पत्येत् हरिण्यः अङ्गसङ्कटः नादिगच्छेत् श्रियं राज्ञः कर्कचिन्न मृत्युमात्मनः बलादिकः स हन्यदः गजो यदा न देय नववाक्यं च भुक्तैर्यत् दुःखसञ्चितं भुक्ते तदपि
तच्चान्यो मधुहेवात् विन्मधु मधुहेवात् विन्मधु सु दुःखो वाच्यते वित्र आशासानं गुग्रहाशिषः मधुहेवाकृतो भुक्तिः यदिर्वै प्रथमेदि नाम रामविकेतं न शृणुयात् यदिर्वाणचरः क्वचित् चक्षेद हरणात् बत्तन् रहि और गीतमोहितां ते प्रत्यवादित्र गीतान् हे जुषन् ग्राम्यानि विवशिताम् आसं गृढ नखो वस्य ऋष्यशृङ्गो मृगीसुतः जिह्वया यः आदि प्रमादिन्या जलहो रस विमोहितः मृत्युमृच्छत्यासद्वृत्तिर्मीनस्तु बलिशर्यता इंद्रियाणि जयन्त्याशु निराहार मनीषिणः अर्जित्वा तु रसनम् तन्निरन्नस्य वर्तते तावत् जितेन्द्रियो न स्यात् विजितान्येन्द्रिय अपमाने न जयेत् रसनम् यावज्जितं सर्वं जिते रसे पिङ्गला नाम व्यस्यः आसीत् विदेहनगरे पुरः दास्यामहे शिक्षितं किञ्चित् निबोध नृपणन्तन सा शरीरं ये कदा कान्तं सङ्गेत उपनेष्यति आवत् काले बहिर्द्वारे विप्रति रूपमुत्तमं मार्ग आगच्छतो वीक्ष्य पुरुषानुपुरुषशवः तान् शुल्कदान वित्तवतः कान्तान् मेनः आत्तकामुका आगतेषु अवयादेषु स संगेदो उपजीविने आप्यन्यः वित्तवान् क्वाभिः आम उपविश्यति बोधतः एवं दुराशया तस्तनेत्र त्वार्यवलम्बति निर्गच्छन्ति परिविशति निषेधम समपत्यते तस्य वित्तशया शुष्यत् वक्त्राया दीनचेतसः निर्वेदः परमो जक्षः चिन्ता हेतुः सुगावः तस्यः निर्विन्नचित्ताय गीतम् शृणु यदा मम निर्वेदः आशापाषाणं वर्षस्य यदा ह्यसिः न ह्यङ्गजात निर्वेदः ह्यदेहवन्तं जिहासति यदा विज्ञानरहितः मनुजो ममतां तप पिङ्गलोवाच अहो मे मोहविदितिं पश्यता अभिजितात्मनः या कान्ता असदः कामं कामये येन बालिशः सन्तं समीपे रमणम अधिप्रथम वित्तप्रथम नित्यमिमं विहाय अहामदं दुःखभयादिमोशोक मोहप्रदं दुच्छमहे पजे अज्ञा अहो मया आत्मः परितापितो वृता साङ्गत्यवृत्त्या आदि विकर्ह्य वार्तयां स्त्रैणान् नरात् या तदृश अणुशोच्यान्त क्रीडितन वित्तम आदिम आत्मनेच्छति यदस्तिभिर्निर्मित वंशवंशीय स्तूणं त्वचा रोमनगैः पिनत्तं शरन्नवद्वारम् आहारमेदत् विन्मत्रपूर्णं मदुपैति कान्या वेदैहणं परेख्यस्मिन् अहं एकैव मूढधीः यान्यस्मिन् चन्य सत्यास्माद् आत्मदात् यान्यम् इच्छन्त्यः सत्य अस्माद् आत्मदात् सत्यस्य आत्मदात् यान्यमिच्छन्ति असत्यस्मात् आत्मदात् काममच्युतात् यान्यमिच्छन्त्य सत्यस्मात् आत्मदात् काममच्युतात् सुहृत् पृष्ठतमो नादः आत्मा चायं शरीरं तं विक्रिय आत्मनैवाहं रमे अनेन यदा रवः क्रियन्ते व्यभजन् कामये कामदा नराः आत्यन्तवन्तो वाजयः देवान् वा कालविद्रुतः नूनमे भगवान् प्रीतो विष्णुः केनापि कर्मणा निर्वदो अयं दुराशाय यन्मे जातः सुगावः मयं स्युर्मन्दवाक्यायः क्लेशः निर्वेदहेतवः येनोडबन्तं निर्हत्यः पुरुषः समुपृच्छति देनो कृतमादाय सरसा राम्यसङ्गतः त्यक्तः दुरासः शरणं रजामे तमादेश्वरं सन्तुष्टः शतदत्येतत् यथा लाभेन जीवति शतदत् एतत् यथा लाभेन जीवति
विहाराम्यम विहारामि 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 अमुनैवाहम् आत्मना रमणेन वै संसारकोऽपि फलितं विषयैर्मुषिते क्षणं ग्रस्तं कालाहिना आत्मानं को अन्यस्त्रादुम् अधीश्वरः आत्मैव ह्यात्मनो गुप्ता निर्वेद्य यदा किलात् अप्रमत्त इदं पश्यति ग्रस्तं कालाहिना जगत् रावणुवाच एवं व्यवसितं मदे दुराशं कान्तदर्शजां चित्तोपशममास्ताय संयम उपवेश आसहि परमं दुःखं नैराश्यं परमं सुखं यदा संचिन्त्य कान्ताशं सुखं स्वस्वाभ पिंगला श्री हरि नम शर्म शर्म गोपिका जोड़स्पन्न गोविंद गोविंद अदनोमोच्चयः ब्राह्मणोवाच परिग्रह दुःखाय यत् यत्प्रियतमं प्रणाम आनन्दं सुखमाप्नोति तत्विद्वान् यस्ताकिञ्चनः सामेषं कुरलं जक्नुर् बलिनो ये निरामिषः तदामेषं परित्यज्य दुःखं समविन्ततः नमे मानापमानपतुस्तो न चिन्ता गेहपुत्रिणाम् आत्मक्रीडाम् आत्मरतिरे विचरः मिह बालवत् पापे विचिन्तः वक्तव्य परमानन्त आपदो यो विमुक्तो जडो बालः यो मुनेभ्यः परं गतः क्वचित् कुमारित्वात्मानं मृणानान् प्रथमागतान् स्वयं दानाह्रयामास क्वाभिः आदेशबन्धुषु तेषाम् अप्यवहारात्तम सालिन रहस्यपार्थिवः अवक्नन्त्यः प्रकोष्ठस्थाश्चक्रुः सङ्गास्पणं महत् सा तज्जुगुप्सितुं मत्वः महदिद्भिर्विता ततः भवञ्चैकैकश सङ्गानुत्वः अन्योरशेषत् यत् अभयरप्यभूतकोशो ह्यपक्नन्त्या स्म सङ्गयोः तत्राप्येकं निरविदत् एकस्मान् अभवत् निरविदत् एकस्मान् न अपवत् तर्हि अन्वशिक्षमिमं तस्यः उपदेशम् अरिन्तम् लोकनानुचरन् यदा लोकतत्त्वविवित्सया वासे बहुनं कलहो भवेत् वार्ता त्वयोरपि एक एव चरेत् तस्मात् कुमार्यः इव कङ्गनः ह्यवक्नन्त्या अस्मसङ्गयोः तत्राप्येकं निरविदत् एकस्मान् न अपवत् ध्वनिः अन्वशिक्षमिमं तस्यः उपदेशम् अरिन्तमः लोकनानुचरन् यदा लोकतत्त्वविवित्सया वासे बहुनं कलहो भवेत् वार्तं त्वयोरपि एक एव चरेत् तस्मात् कुमार्य इव कङ्कणः मन एकत्र संयोज्य जितश्वासो जितासनः वैराग्य अभ्यासयोगिनः स्त्रियमाणम् अदन्त्रितः यस्मिन् मनः तत्त्वपदं यतेते शनैः शनिर्मुञ्चति कर्मरेणुन्यं सत्परिवर्तनरजस्तमश्च हृदय निर्वाणं विवेद्यनिन्तनं यदैवम् आत्मन्य अवृत्तचित्तो तदैवम् आत्मन्य अवृत्तचित्तो न वेद किञ्चित् बहिरन्तरं वा एदृशकालं नृपतिं रजन्तं यशो गतात्मा न तदर्श पार्श्वे एकचार्य निगतः स्यात् अप्रमत्तः गुहाशयः आलक्ष्यमाणः आचार्यमुनिरेको अल्पभाषणः गृहारम्भो आदिदुःखायः विपुलश्च अत्रुवात्मनः सूर्य सर्वफलकृतम व्यस्मः प्रविश्य सुगमयः एको नारायणो देव पूर्वसृष्टं स्वमायया समृद्ध सरस्वती कालकालयः कल्पन्ते इदमेश्वरः एक एवातिरिह अबुद्ध आत्माधारो अगिराशयः कालेन आत्मा अनुभावेन साम्य निदासु शक्तिषु कालेन आत्मा अनुभावेन साम्यं निदासु शक्तिषु सत्वादिषु आदिपुरुषः प्रधानपुरुषः परः परावरणं परमः अस्तेः कैवल्य संख्यदः केवल अनुभव आनन्द सन्दोहो निरुपाधिकः केवल आत्मानुभावेन स्ममायं त्रिगुणात्मिकां संक्षोभयन् सुजत्यादः तयः सूत्रमदिन्तम् तामाह त्रिगुणव्यक्तिं सुजन्तिं विश्वदमुखम् यस्मिन् प्रवृत्तमिदं यस्मिन् येनः संसरते पुमान् यतो न नाविर् हृदयादूर्णं सन्दत्य वक्रतः तया विहृत्य भूयस्तां वसत्येवं महेश्वरः तया विहृत्य भूयस्तां वसत्येवं महेश्वरः यत्र यत्र मनोहरेहि मुरारयत् सकलं धिया
स्नेहत त्वषत भयत वाभिः आदि तत्तत् स्वरूपताम् ईडपसश्रुतं ध्यायेन कुट्यं तेन प्रवेशतः यादि तत्सात्पदां राजन् पूर्वरूपं वसन्त्यजन् एवं गुरुप्य यद्यप्य येषां मे शिक्षिता मतिः स्वात्मा उपशिक्षितं बुद्धिं शृणु मे अदप्रभः देहो गुरुर्मम विरक्ति विवेक हेतु विप्रतस्म सत्त्वनितनं सतताच्युतर्कं तत्त्वज्ञानेन विमृशामि यदा तथापि पारक्यमित्यवसितो विश्राम्यसङ्गः विश्राम्यसङ्गः जायत्मजातं पाशुकृत्य गृहाप्तवर्गान् प्रश्नादि यत्प्रिय चिकीर्षदया वेतन्वन् स्वान्ते सकृत समवरुत्तधन स्वान्ते सकृत समवरुत्तधन स देह श्वास्के बीजम् अवसीदति वृक्षधर्मा जैकैगतो अवकर्षति गर्हितर्षः शिष्णुः अन्यतस्त्वकुदरम् श्रवणं कुतश्चित् प्राणो अन्यतश्च श्रवणदृक् क्वच कर्मशक्तिर्बह्यः सपत्न्य इव गेहपतिं लुडन्ति षष्ठा पुराणैः विविधान् यचया आत्मशक्त्या वृक्षान् शरीरशुभपशून् अगतं समत्य मत्स्यान् तैस्तर अदुष्टहृदयः पुरुषं विदाय ब्रह्मावलोकतिष्णुं मुदमाप देवः प्राप्तः सुदुर्लभमितं बहुसम्भवान्ते मानुष्यमात्तदम् अनित्यमभीह धीरः दुर्लभं यदेतद्न पदेत् अणुमृत्य यावन् निश्चयसाय विषयः खलु सल्पतः स्यात् एवं सञ्जातवैराग्यः वीक्षाणालोक आत्मनि विचरामि महीमेदं मुक्तसङ्ग अनहङ्कृतिः न ह्यकस्मात् गुरोर्ज्ञानं सुस्तरं स्यात् सुपुष्कलम् यत्र मनोदेहि तारयत् सकलं धियः कीडव्यसुष्कृतं ध्यायेन कुत्यं तेन प्रवेशतः इत्यादि तत्सात्पदां राजन् पूर्वरूपम् असन्त्यजन् पूर्वं गुरुप्य यद्यप्य येषां मे शिक्षिता मतिः स्वात्मोपशिक्षितां बुद्धिं शृणु मे वदत प्रभो देहो गुरुर्मम विरक्ति विवेक हेतुर्विप्रतस्म सत्त्वनितनं सतताच्युतर्कं तत्त्वाञ्जनेन विमृशामि यदा तथापि पारक्यमित्यवसितो विचराम्यसङ्गः जायत्मजात् पशुकृत्य गृहाप्तवर्गान् भुष्णादि यत्प्रियचिकीर्षुतया वितन्वन् स्वान्ते सकृत समवरुत्तधनः स देहः श्वास्के बीजम् अवसीदति वृक्षधर्मा जिह्वैकतो अमुम् अवकर्षति गर्हितर्षः शिष्णु अन्यतस्तकुदरं श्रवणं कुतश्चित् प्राणो अन्यतश्च चपलदृक् क्वच कर्मशक्तिर्बह्यः सपत्न्य इव गेहपतिं लुडन्ति षष्ठा पुराणी विविधान् यचया आत्मशक्त्या वृक्षान् शरीरशुभपशून् अगतं च मत्स्यान् तैस्तर अदुष्टहृदयः पुरुषं विदाय ब्रह्मावलोकतिष्णुं मुदमाप देवः तैस्तर अदुष्टहृदयः पुरुषं विदाय ब्रह्मावलोकतिष्णुं मुदमाप देवः तप्तः सुदुर्लभमिदं बहु सम्भवान्ते मानुष्यमत्तदम् अनित्यम् अभीह धीरः दुर्लभं यदेतन्न पदेत् अणुमृत्यो यावन् निश्चयसाय विषयः खलु सल्पतः स्यात् एवं सञ्जातवैराग्यः विज्ञानालोक आत्मनि विचरामि महीमेदं मुक्तसङ्ग अनहङ्कृतैः न ह्यकस्मात् गुरोर्ज्ञानं सुस्थिरं स्यात् सुपुष्कलं ब्रह्मैदत् अद्वितीयं वै गीयते बहुदर्शिभिः शिवहोण च इत्युक्तः स यदुमविप्रस्तमामन्त्र्य गभीरदिः वन्दिताप्यात्यतो राक्तः ययो प्रीतो यथा गतम् विप्रस्तम् आमन्त्र्य
विप्रस्थ महामंत्री गभीरति पंचत अप्यत्यदो राक्ता व्ययुः प्रेदो यदा गतम अवदत वच सत्ता पूर्वेशम नह स पूर्वचः सर्वसंग विनिर्मुक्तः समचित्तो बभूवः. ஏன் ஸ்லோவாக படிச்சுன்னா அருமையான உபதேசம். கொஞ்சம் புரிஞ்சுக்கிற மாதிரி படிக்கலான்ட்டு படித்தேன். ஆனால் கொஞ்சம் புரிஞ்சுக்கினா நம்மளுக்கு கடைபிடிக்கிறதுக்கு உதவுமே அப்படின்னு அவ்வளோ அருமையாக இருக்குது. என்ன மாதிரி சொல்கிறாரு பாரு இந்த உபதேசம். இந்த 24 குருக்கள் ரொம்ப பிடிக்கும். அதான் கொஞ்சம் ஸ்லோவாக படித்தேன் கடைசியில். சரி, ஸ்ரீ ஹரிநக சர்ம கோபிகா ஜீவனஸ்மரம் கோவிந்த கோவிந்தா. எவ்வளோ பெரிய பெரிய விஷயம் சிம்பிளாக சொல்லிக்கிறாங்க பத்தியா. ஒரு பறவை வச்சு, ஒரு சமுத்திரத்தை வச்சு, இது மாதிரிலாம் சான்ஸே இல்லை. சரி, 10வது அத்தியாயம் படிக்கலாம். ஸ்ரீ ஹரிநக சர்ம கோபிகா ஜீவனஸ்மரம் கோவிந்த கோவிந்தா. அதர்ஷமத்தியாய ஸ்ரீ பகவானுவாச்ச மயோதிதேஷு அவஹிதः स्वधर्मेश महमताशय वर्णाश्रम कुलाचार महात्मा समाचरित. राम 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 सिद्धवदे राम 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 राम. श्री हरि नमः श्री हरि नमः श्री हरि नमः. गोपिका जीवनस्मरण गोविंद गोविंद. அது 10வது ஸ்ரீமத் பாகவதத்தில் 11 ஸ்கந்தத்தில் 10வது அத்தியாயம் பாராயணம் பண்ணலாம். அது 10வது ஸ்ரீ பகவானுவாச்ச மயோதிதேஷு அவஹித ஸ்வதர்மேஷு மதாசய ஸ்வர்ணாசிரம குலாச்சாரம் அகாமாத்மா சுச்சா சமாச்சரித் அன்பிக்ஷேத் விசுத்தாத்மதேகினாம் ஸ்ரீயாத்மனாம் உனேஷு தத்வத தியானன சர்வாரம்ப விபர்ஜயம் சுப்தஸ்ய விஷயா லோகோ ध्यायतोन्पादमलतः नाणत्वगत्वात् विवलस्ततः वेदात्मदीर्घुणैः निवृत्तं कर्म से वेदः प्रवृत्तं मत्परस्त्यजेत्. यज्ञासायां सम्प्रवृत्तो नात्र यत् कर्मचोदनां यमन विष्णुं से वेदः यमन सम्मत्परः क्वचित् मताभिक्त्यं गुरुं शान्तम् उपासीद मतात्मकम् अमान्यमत्सरः दक्षो निर्ममः दृढ़ सौहृदः असत्वर अर्थजिज्ञासन अनसूयुर अमोघवाक् जायावत्यः क्षेत्रस्वजनं द्रविणादिषु उदासीन समं पश्यन् सर्वेष्वत् विवात्मनः विलक्षणस्थूल सूक्ष्मात् देहादात्मेक्षिता स्वदृक् यदाग्निदारुणो दाह्यात् दाहगो अन्यप्रभाषकः निरोधोत्पत्त्याणु बृहन्नाणात्वं तत्त्वदानुगुणान् अन्धप्रविष्ट आदित्यः एवं देहगुणान् परः यो असुगुणे विरचितो देहो अयम पुरुषस्य हि संसारस्तन्निबन्तो अयम पुंसो विद्याचितात्मनः तस्माद् जिज्ञास्य आत्मानम् आत्मस्थं केवलं परमसंगम्यः निरसेदेत् वस्तुबुद्धिं यदाक्रमम् आचार्य अरणिरात्यः स्यादन्देवास्युत्तरारणिः तत्सन्तान प्रवचनम विद्यासन्तिः सुखवहक वैशारथिः साधि विशुद्धबुद्धिर्दुनोदि मायां गुणसम्प्रसूतां गुणां च सन्तक्ष्य यदात्ममेतत् स्वयं च साम्यत्यसमित् यदाग्निः आदेशं कर्मकर्तॄणां भोक्तॄणां सुगतकुयः नानात्वमदविद्यत्वं लोककालागमात्मनां मन्यस्य सर्वभावानां संस्थः सौत्पत्तिः यदा तत्तदा कृतिभेदेन तत्तदा कृतिभेदेन जायते विद्यते च देहि एवम् अभ्यङ्ग सर्वेषां देहिनां देहयोगतः काल अवयवतः सन्ति भावः जन्मादयो असकृत् अत्रापि कर्मणां कर्तृ अस्वातन्त्र्यं च लक्ष्यते भक्तश्च दुःखसुखयोः कौन भक्तो व्यवसम भजत न देहिनां सुखं किंचित् विद्यते विदुषामपि तथा च दुःखं मूढानां विदाहङ्करणं परम यदि प्राप्तं विघातं च जानन्ति सुखदुःखयोः दे अप्यत्त न विदुर्योगं मृत्युर्नः प्रभवेत् यदा कौन भक्तः सुखयत्येनं कामव मृत्युरान्तिके आघातं नियमानस्य पत्यस्येव न दुष्टितः शुद्धं च दुष्टवत् दुष्टं स्वत्तासो या आत्या व्यय स्पर्धासु
व्यव्ययैः बह्वन्तराय कामत्वात् कृषिश्चाश्च श्रुतं च दृष्टवत् दुष्टमं स्पर्धासूय आत्ययव्ययैः बह्वन्तराय कामत्वात् कृषिवश्चापि निष्फलम् अन्तराये अभिहतो यदि धर्मः स्मनुष्ठितः देनभिः निर्जितं स्थानं यदः गच्छति तत्क्षण एष्टः देवता यज्ञः स्वलोकं यादिक्याक्तिकः भुञ्चतः देवदेव तत्र भगवान् दिव्यान् राज्यदान् स्वपुण्यो वचते सुप्रहे विमानः उपगीयते गन्धर्वे विहरणमध्ये देवी नाम सत्यवेशतृक् श्रीभिः कामखयालिनः किङ्किणीचालमालिना क्रीडन्नः वेदात्मपादम सुराघरेषु निर्पतः तावत् प्रमोदते स्वर्गे यावत् पुण्यं समाप्यते क्षीणं पुण्यः पदत्यर्भाक् अर्भागनिच्छन् पदत्यर्भाक् अनिच्छन् कालचालितः यत्यधर्मरतः सङ्गादसतां वाजितेन्द्रियः कामात्मा प्रभुणो लब्धः स्त्रैणो बोधविहिंसकः बोधन् अभिदिनाम् आरप्यः पेदपोदकणान् रचन् नरकाणवसो जन्तुगत्वः याच्युल्पणं ततमतमः कर्माणि दुःखदर्काणि कुर्वन् देहेन दैहि पुनः देहमावजते तत्र किं सुखं मर्त्यधर्मिणः लोहानं लोहपालानं मद्भयं कल्पजीविनां ब्रह्मणोऽपि भयं दत्तः ते परायुधः परायुषः गुणा सुजन्ति कर्मणि गुणः अणुसुजते गुणान् जीवस्तु गुणसंयुक्तः पुङ्क्ते कर्मफलाञ्जसो यावत् स्यात् गुणवैषम्यं धावन् नाणत्वमात्मनः यावत् पारतन्त्र्यं तदैव हि यावदस्यास्वतन्त्रत्वं तावदीश्वरदो वयं यदत् सम उवासीरंस्ते मुह्यन्ते सुचार्पितः कालः आत्माहुदो आगमो लोकः स्वभावो धर्म एव च इति माम बहुधः प्राहुर्गुणव्यधिकरे सदि वत्तोवाच गुणेषु वर्तमानो अपि देहजेष्व अणभावरतः गुणेर्न पत्यते देहि पत्यते वा कथं विभो कथं वर्त्यते विहरेत् कैर्वः ज्ञायते न्यायेते लक्षणैः किं पुञ्चीदोत् चैदासीद यादि वा एतदच्युत मे ब्रूहि प्रश्नविताम्बरः नित्यमुक्तः नित्यबद्धः एक एवेदि मे भ्रमः श्रीहरे नमः इति श्रीमद्भागवते महापुराणे संहितायां एकादशस्कन्धे भगवद्गीतासंवादे दशमोऽध्यायः श्रीहरे नमः शर्मश्वरे नमः स्मरणं गोविन्द गोविन्द आदि एकादशाध्यायः श्रीभगवानुवाच भक्तमुक्त यदि व्याख्यो ऐक्यगुणधर्मेण वस्तुतः गुणस्य मायामूलत्वान्न मे मोक्षो न पन्तलं सोगमोह सुखं दुःखं देहावद्यश्च मायः स्वप्नः यदा आत्मनक्यादिः संशोधिर्न तु वास्तवी विद्याविद्ये मम तनु वेत्युत्तम शरीरिणम मोक्षबन्धकरी अत्यह मायया मे विनिर्मितिः एकस्यैव ममांसस्य देवस्यैव महामतिः बन्धो अस्य अविद्याया अनादिर्विद्यया च तथेतरः अधवत्तस्य मुक्तस्य वैलक्षण्यं वदामि ते वृत्तधर्मिणो स्ताद् स्तदीयेकधर्मिणे सुवर्णवेदौ चतुर्षौ सहायौ यतुर्चयैदौ उदनीडौ च वृक्षे एकस्तयोः खादति पिप्पलान्न मञ्जो निरन्नो अपि बलेन भूयान् आत्मनमन्यं चस वेदविद्वान् अभिप्पलादो न तु पिप्पलादः यो अविद्ययः युक् सदो नित्यपत्तः विद्यामयो यः सदो नित्यमुक्तः देहस्थाभिन देहस्थो विद्वान् स्वप्नात् यतोत्थितः अदेहस्थापि देहस्थः कुमुदिः स्वप्नतृक् यदा इन्द्रियार्थेषु गुणैरभिगुणेषु च गृह्यमाणेषु अहङ्कुर्यान्न विद्वान् यस्तु अभिक्रियः दैवाधीनं शरीरास्मिन् गुणोपाव्येन कर्मणः वर्तमानः अबुधस्तत्र कर्तास्मीति निपत्यते एवं विरक्तशयनः आसनाडनमज्जने दर्शनस्पर्शन भोजन श्रवणादिषु न ततः पत्यते विद्वांस्तत्र तत्रातयन् गुणान् प्रकृतिस्थ अप्यसंसक्तो यदाकं सविधानिलः वैशारत्यक्षया संग शिदया छिन्न संशयः परिपुत्त इव स्वप्नान् नाणत्वात् विनिवर्तते यस्य स्युर्वेदसङ्कल्पः प्राणेन्द्रिय मनोदियां प्रत्ययः स विनिर्मुक्तो देहस्थभिः तद्गुणैः यशात्मा हिंस्यते हिंसैर्येन किञ्चित् यतोषया आच्छेदवः क्वचित् तत्र न व्यतिक्रियते बुधः न स्तुभितः निन्त्यते
पूर्वतः सात्वसात् वह वदतो गुणदोषाप्यं वर्जितः समत्रुं मुनिः न कुर्यान्न वदेत् किञ्चिन्न ध्यायेत् सात्वसात् वा आत्मरामाणयः प्रत्यः विचरेत् जडवन्मुनिः शब्दब्रह्मणि निष्ठादो न निष्ठायात् परे यदि श्रमस्तस्य श्रमफलो ह्यदेनुमिव रक्षतः हां दुक्तदोहाम् असतिं च भाज्यं देहं पराधीनम् असत्प्रजां च वित्तं प्रदित्तीकृतमङ्गवाचम हीना मया रक्षति दुःखदुःखी यास्यां नमः पावनमङ्गकर्मः स्थितत्वप्राणनिरोधमस्नस्यं एलावते रेप्सितं जन्म वा स्यात् पन्त्यां गिरां ताम बिभ्रियान्न गिदिरः एवं जिज्ञासया बोह्य प्राणत्वं परमात्मनि वारमेते विरजं मनः मय्यप्यं सर्वगे यत्यनेषु मनः ब्रह्मणि निश्चलम् मयि सर्वाणि कर्माणि निरवक्षः समाचर शतालुर्मे कदा शृण्वन् सवत्रः लोकपावनिः मयन् अनुस्मरन् कर्मः जन्मः चावि नयन् तुमुः मतत्तेः कर्मकामात्तान् आचरन् मदपाश्रयः लभते निश्चलां भक्तिं मयि उत्तमसनातने सत्सङ्गलप्तया भक्तिः महिमां स उपासिता सभे महि दर्शितं तद्भिर् अंजसा विन्थते पदम् उद्वाच साधु तवत्तम श्लोक मदः कीतृक्विद प्रभो भक्तिस्त्वय्युपयुज्यते कीतृषे सद्भिरातृता एतन्मे पुरुषाध्यक्ष लोकाध्यक्ष जगत्प्रभो प्रणदाय अनुरक्ताय प्रवन्नाय च भक्त्यताम त्वं ब्रह्मः परं व्योमः पुरुषः प्रकृतिपरः अवतीर्ण असि भगवन् स्वेच्छोपात् पृथक् बभुः श्रीभगवानुवाच कृपालुर् अकृतद्रोहस्दिग्दिदीक्षुः सर्वदेहिनां सत्यसार अणुवत्यात्मसमः सर्वोपकारकः कामिर् अहदिदान्तो मुदः शुचिर् अकिञ्चनः अनेको विदमुख्यशान्तः स्थिरः मच्चरणो मुनिः अप्रमत्तो गभीरात्मा प्रतिमान जितषड्गुणः आमानि मानदकल्पः मैत्रः कारणिकः कविः आज्ञा एवं गुणान् दोषणमयः अधिष्ठानपि स्वगान् धर्मान् सन्त्यज्य यः सर्वान् मां भजेत स सत्तमः ज्ञात्वा अज्ञात्वात् एव हि मां यावान् यश्चास्मि यातृशः भजन् तनन्यभावनः देमे भक्ततमा स्मता मल्लिङ्गमद्भक्तजन दर्शन स्पर्शनाचनं परिचर्यास्तुतिः प्रह्व गुणकर्माणि कीर्तनं मत्कथा श्रवणे सत्तः मधुरत्याणमुत्तमः सर्वलाभोपहरणं दास्यन् आत्मनिवेदनं मज्जन्म कर्म कथनं मम पर्वानुमोदनं गीतताण्डववादित्र गोष्ठीभिर्मद्गृहोत्सवः यात्रा बलिविधानं च सर्ववार्षिकपर्वसु वैदिकतान्त्रिकी तीक्षः मदीय व्रतधारणम् अमाच्यास्तापने श्रद्धः स्वतः संहत्य चोद्यमः उद्यानभवना क्रीडं पुरमन्दिरकर्मणि सम्मार्जनोपलेपाप्यां शेखमण्डलवर्तनिः गुरुशुश्रूषणं वाक्यं दासवत् यत् अमाययः अमणित्वम् अदम्बित्वं कृतस्य अपरिकीर्तनम् अविद्येवावलोकम्यः नोपयुज्यान् निवेदितं यत् यविष्टतमं लोके यच्चादिप्रियमात्मनः तत्तन्निवेदयन्मह्यं तदा अनन्त्यायं कल्पते सूर्यः अग्निब्राह्मणो गावो वैष्णवः कम मरुज्जलम बोरात्मः सर्वबोधानिः भद्रः भोजापता निच्मे सूर्यदु विद्यया त्रयः अभिषाक्नो यजते माम् आदित्येन विप्राकृहे गोष्वङ्ग यवसादिना वैष्णवे बन्धसत्कृत्या हृदिकेः ध्याननिष्ठया वायुः मुख्यधिया द्वयः द्रव्यस्तोयम् पुरस्कृतैः स्तण्डिले मन्त्रहृदये भोगिरात्मानमात्मने क्षेत्रक्षन् सर्वबोधेश सामर्थ्येन यजेत परमां दिश्येषु इति मत्रूपं संगचक्रगदाम्बुजैः युक्तं चतुर्भुजं शान्तं ध्यायन् अच्युत समाहितः इष्टापूर्तेन मामेवं यो भजते समाहितः लभते मयि सद्भक्तिं मत्स्मृतिः साधुसेवया प्रायेण भक्तियोगेन सत्संगेन न विनोत्तव नो वायो विद्यते सत्संगं प्रायणं हि सतामहम् अधीतत् परमं गुह्यं शृण्वतो यदनन्तरं सुगोप्यमपि वक्ष्यामि त्वं मे भृत्यः सुहृतसखा श्रीहरेण शरणं गोपिकाचमनस्मरणं गोविन्द गोविन्द अदत्वादसत्यः श्रीभगवानुवाच न रोदयति मां द्योः न साङ्ख्यं धर्म एव च न स्वाध्यायस्तपस्त्यागो
नेष्टापूर्तं न दक्षिणा तथा हि यज्ञसन्तांसि ते तन्हे नियमा यमा यदा वरुन्ते सत्सङ्गः सर्वसङ्गभो हि माम सत्सङ्गेन हि तैतयः याददाना मृगा खगाः कान्दर्वाप्सरसो लाभः सिद्धश्चारण मुख्यगाः विद्याधरा मनुष्येषु वैश्यासूत्रस्त्रयो अन्त्यजाः अजस्तम प्रकृतिस्तः तस्मिन् युगे अनगम् युगे अनगे बहवो मत्पदं प्राप्तस्ताष्ट्रगाया राष्ट्रगायादवादयः वृषपर्व बलिर्वाणो मयश्चाद विभीषणः सुग्रीवः हनुमान् वृक्षो अजो गत्रो बलिपदः व्याधकुब्च रजोगोप्यः यज्ञपत्न्यस्तदापरे दे नादित श्रुतिगणः नोवासितं महत्तमः अवराधतप्तवसः सत्सङ्गान् मामुपागतः केवलेन हि भावेन गोप्यो गावो लः मृगाः के ये अन्यः मोडतीयो नागसिद्धः मामियुरञ्जसा यम्नयोगेन साङ्ख्येन दानकृत तव अत्वरिः व्याख्यास्वात्याय संन्यासैः प्राप्नुयात् यत्नवानपि रामेण सप्तं मधुरां प्रणीते स्वाबल्किना मयि अनुरक्तचित्तः विकाडभावेन न मे वियोगः तीव्रतयो अन्यं चतुर्षुः सुखाय तास्तदा शवः प्रेष्ठतमेन नीतः मयैव वृन्दावनगोचरेण क्षणात्तवत्तः पुनरङ्गवदासां हीना मयः कल्पसमा बभूवुः दानावितन् मयि अनुषङ्गबद्धः धियः स्वात्मानम् अधस्तभेदम् स्वम् आत्मानम् अधस्तभेदम् यदा समः मुनिः अप्तयुद्धो ये नात्य प्रविष्ट इव नामरूपे मत्कामरमणं जारमस्वरूप विदो अबलाः जारमस्वरूप विदो अबलाः ब्रह्म परमं प्राभः संगच्छद सहर्षः तस्मात्त्वम् उत्तव उत्सृज्य चोदनां प्रतिचोदनां तस्मात्त्वम् उत्तवसृज्य चोदनां प्रतिचोदनां प्रवृत्तं च निवृत्तं च शोधयं सतमेव च मामेकम् एव शरणम् आत्मानं सर्वदेहिनां याहि सर्वात्मभावेन मया स्याः शकुदोपयः उत्तवाच संशयः शृण्वदो भाषमन्तवः योगेश्वरेश्वरः न निवर्तते आत्मस्तु येन प्राप्यते मे मनः। श्रीभगवानुवाच स एष जीवो व्यवहारप्रसूतिः प्राणयोगोषेण गुहां प्रविष्टः मनोमयं सूक्ष्मं विवेद्य सद्रूपं मात्रास्वरो वर्ण इति स्तविष्टः यथा नळके अनिलबन्तुरूक्ष्मा बलेनः तारुण्य अधिमत्यमानः अणुप्रजादुह्यविषः समित्यते तदेव मे त्यक्तरियम हि बाणी एवं गतिः कर्म गतिर्पि सर्गो प्राणरसोऽतृक् स्पर्श श्रुतिश्च संकल्प विज्ञानम् अदाभिमानः सूत्रम् अजस्तत्त्वतमो विकारः ऐहि जीवस्त्रीवृत्त अब्जयोनिर् अव्यक्त एको वयसा च आद्यः सृष्टशक्तिर्बहुदेव बाधिः बीजानि योनिं प्रतिपत्यमयत्तत् यस्मिन्नितं प्रोतम् अशेषमोदं फलो यदा तन्तविधानसंस्थः एष संसारतरः पुराणः कर्मात्मकः पुण्यफले प्रसूदे ते अस्किद्बीजः सदमूलस्त्रीनाळः पञ्चस्कन्धः पञ्चरसप्रसूदिः अशैकशाखो ते सुवर्णनीड स्त्रीवल्कलो ते फलो अर्कं प्रविष्टः अदन्ति चैकं फलमस्किमुत्तरामेचर एकम् अरण्यवासाः हंसाय एकम बहुरूपं विज्येत् मायामयं वेदम एवं गुरुवासनयैकभक्त्या विद्याकुडारेण स्थितेन तीरः अपृश्च जीवाशयम् अप्रमत्तः सम्पत्य चात्मानमद त्यजास्त्रं श्रीहरे नमः शर्मः गोपिका जीवनस्मरण गोविंद गोविंद अद त्रयोदश अध्यायः இந்த அத்தியாயத்தோட ஆறாவது நாள் பாராயணம் பூர்த்தி அடையுது அம்சாக்கியானம். श्री भगवानुवाच सत्त्वं रजस्तमेति गुणः बुद्धिर्न चात्मनः सत्त्वेन आत्मन्यतो सत्त्वेन अन्यतमो अन्यत् सत्त्वं सत्त्वेन चैव हि सत्त्वधर्मः भवेत् वृत्तत्वपुंसं भक्तिलक्षणः सात्विको वासुया सत्त्वं ततो धर्म प्रवर्तते धर्मरजस्तमो अन्यत् सत्त्ववृत्तिरनुत्तमः आशुनश्यति तन्मूलः ह्यधर्म उभये अदे आगमो अब प्रजादेशः कालकर्म च जन्म च ध्यानं मंत्र अद संस्कारः दशे देहे गुणहेतवः तत् सात्विकं ये वैषां
यत् वृत्तः प्रचक्षते यन्तन्ते तामसं तत् राजसं तत्तुपेक्षितं सात्विकान्येव सेवेद पमन सत्य विवृतये अदो धर्मस्तदो ज्ञानं यावत् तस्मदिरवोहनं वेण वेण संघर्षजः वक्निर्दक्त्वा साम्यति तत्फलम् एवं गुणं व्यत्ययजो देहः साम्यति तत्प्रियः उत्तोवाच विदन्ति मत्यः प्रायेण विषयान् पदमापतनं तदा विमुञ्चते कृष्णः तत्कथं खगराजवत् श्रीभगवानुवाच अहमित्यन्यथा बुद्धिः प्रमत्तस्य यदा हृदि उत्सल्पति रजोघोरम् अदो वैखारिकं मनः अजोयुक्तस्य मनसः संकल्पः सविकल्पकः अदो कामगुणत्यानतदुत्सहः स्याद्ति दुर्मतेः करोति कामवशः कर्मन् अभिजितेन्द्रियः दुःखतर्काणि संभस्यन् रजो वेगविमोहितः अजस्तमप्यं यद्भिः दित्वान् विक्षिप्ततिः पुनः अदन्त्रदो मनोयञ्चन् देशदृष्टिर्न सज्जते अप्रमत्त अणुयुज्येत मनोमयि अर्पयञ्चनैः अनिर्विण्णो यदा कालं जितश्वासजितासनः यदा मन्योग आदिष्टो मत्स्येः सनकादिभिः सद्बुद्धमन आकर्ष्य मय्यत्त आवेश्यते यदा उद्वाच यदा त्वं सनकादिभ्यो येन रूपेण केशव योगमादिष्टवान् ये दत्त रूपमिच्छामि वेदितं श्रीभगवानुवाच तत्र हिरण्यकल्पस्य मानसः सनकादयः कल्पस्य प्रदं सूक्ष्मं योगस्यैकान्तिकीं गतिं सनकादयोचो उनेष्वाविशते चेदुः गुणश्चेदस्य न च प्रभो कथमन्योन्य संत्यागो मुमुक्षुरदितिदिशोः श्रीभगवानुवाच एवं पृष्ठ महादेवः स्वयंबोधभावनः ध्यायमाण प्रश्नबीजं नाप्यपत्यत कर्मतिः समम् अचिन्तयत् देवः प्रश्नपारतिदिशया तस्याहं हंसरूपेण सहासम् अगमं तथा दृष्ट्वा मां तदुपप्रजः पादाभिवन्दनं ब्राह्मणाकृतः कृत्वा पप्रचु को भवानिति इत्यह मुनिः पृष्टस्तत्त्वजिज्ञासुभिस्तदा यदवोचम् अहं देप्यस तदुत्तव निबोध मे वस्तुनो यत्यनात्मम् आत्मनः प्रश्नयितुसः कथं घटेत वो विप्रः वक्तुर्वा मे क आशयः पञ्चात्मकेषु बोधेषु समानेषु च वस्तुतः को भवानिति प्रश्नः वाचारम्भो ह्यणत्तकः मनसा वचसा दृष्ट्या गृह्यते अन्यद् अभिन्द्रियैः अहमेव न स्मर्त यदि बुद्ध्यत्वमञ्जसा गुणेशाविशते चेतः गुणश्चेदसि च प्रजः देवस्य देह उभयं गुणश्चेद महात्मदात्मनः गुणश्चाविशच्चित्तमभीष्टं गुणसेवैः गुणाश्च चित्तप्रभः मत्प्रभ उभयं त्यजेत् जाग्रत् स्वप्न सुषुप्तं च गुणतो बुद्धिवृत्तयः दासां विलक्षणः जीवः साक्षित्वेन विनिश्चितः यस्य संशयति बन्तो अयम् आत्मनो गुणवृत्तितः वैदुर्यस्थितो जह्यात् त्यागस्तत् गुणचेतसाम् अहङ्कारकृतं बन्धम् आत्मनः अर्थे विपद्यजम् यत्र निवृत्य संसारचिन्तां दुर्यः स्थितमस्त्यजेत् यावन् अनात्तति वंश न निवर्त्येत युक्तिभिः जागत्यपि स्वपन्नज्ञे स्वप्ने जागरणं यथा असत्पात् आत्मनो अन्येषां भावानां तत्कृता पिता कदिह हेदवश्चास्यं तथा स्वप्नदोषो यदा यो जागरे बहिरनुक्षणधर्मिणो अर्थान् भुक्ते समस्त करणे हृदि तत्सतृक्षान् स्वप्ने सशुप्त उपसंहरते स एकः स्मृत्यन्वयात् त्रिगुणवृत्तित्रिक् इन्द्रियेशः एवं वृष्यगुणतः मनसस्त्रयवस्थां मन्मायया मयि कृतः इति निश्चितार्थाः सञ्चित्य अर्थम् अनुमानं सदुक्तिदीक्ष्ण ज्ञानासिन वैदमाखिल संशयादिं ऐक्षते विप्रमद्भिदं मनसो विलासमदृष्टं विनष्टमधिलोलं मलादचक्रं विज्ञानमेकम् उरुदेव विवादि मायः स्वप्नस्थगिता गुणविसर्गकृतो विकल्पः दृष्टिं ततः प्रतिनिवर्त्य निवृत्ततृष्णस्तूष्णीं भवेन् निच सुखानुभवो निरीहः सन्दृश्यते क्वच यदिदम् अवस्तु बुद्ध्या तक्तं प्रमायन भवेत् स्मृतिर्
आणिपादात् स्मृतिर् आणिपादात् देहं च स्मरम् अवस्थितम् उत्थितं बाहसित न पश्यति यद् अत्यगमत् स्वरूपम् दैवादुभेदमुद दैवादभेदमुद दैववसादुभेदम् असो यदा परिकृतं मदिना मतन्तः देहोऽभिदैववशः खलु कर्म यावत् स्वारम्भकं तदि समीक्षते एव सासुः तं स प्रपञ्चम् अधिरूढसमाधियोगः स्वप्नं पुनर्न भजते प्रतिपुत्तवस्तुः यदेतत् उक्तं यदे मयि तत् उक्तं वो तत्रः गुह्यं यत् साङ्ख्ययोगयोः ज्ञानधर्म आगतं त्यक्तं यद् युष्मद्धर्म विवक्षयः अहं योगस्य साङ्ख्यस्य सत्यस्य तस्य विदेशः परायण तेजसष्टः श्रियः कीर्ते तमस्य च मां भजन्ति गुणाः सर्वे निर्गुणं निरपेक्षकं सुहृदं प्रियमात्मानं साम्यसङ्गादयो अगुणः यदि मे चिन्न सन्देहः मुनिय सनघातयः सपाचयित्वा परयः भक्त्या प्रणत संस्तवैः धैर्यः पूजितः सम्यक् संस्कृतः परमशिभिः प्रत्ययाय स्वं दाव पश्यतः परमष्टिनः इति श्रीमद्भागवते महापुराणे पादसंहितायाम् एकादशस्कन्धे त्रयोदशाध्यायः अथ चतुर्दशाध्यायः उतोवाच वदन्ति कृष्ण श्रेयांसे बहूनि ब्रह्मवादिनः देशं विकल्पप्राधान्यम् उदाहो योगमुख्यतः श्रीहरे नमः शरणः गोपिकार्जुनस्मरणं गोविन्द गोविन्द जय जानकीनाथस्मरणं जय जय राम राम आंजनेय स्वामी की जय हर पार्वतीपति हर महादेव सिद्धिविनायक स्वामी की जय आंजनेय स्वामी की जय सौरसाधमण की जय स्वस्ति प्रजाभ्यः परिपालयन्तः न्यायेन मार्गेण महिमांशः को ब्राह्मणेभ्यः सोमस्ते नित्यं लोकाः समस्ताः सुखिनः भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायण इति समर्पयामि श्री कृष्णार्पणमस्तु श्रीरामार्पणमस्तु सीतापदे राम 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 इतोட வந்து ஆறாவது நாள் பாராயணம் பூர்த்தி அடையுது ராம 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 அடுத்தது 14வது அத்தியாயத்திலிருந்து பாராயணம் பண்ணோம் 7வது நாள் பாராயணம் ரொம்ப விசேஷம் 7வது நாள் பூர்த்தி அடையுது இந்த புருஷோத்தம மாசத்துல அருமையாக பகவானுடைய அனுகிரகத்தினால நல்லபடியாக இந்த சப்தாகம் முறையில் இந்த பாகவதம் பூர்த்தி அடையுது என்ன பண்ணுறது ஒரே ஆள் படிக்கணும் ஸ்டெமினா வேணும் அதனால வந்து கொஞ்சம் விட்டு விட்டு தான் படிக்க வேண்டியதாக இருக்குது என்ன பண்ணுறது மற்ற வேலைகளையும் பார்க்கணும் அதெல்லாம் பார்த்துட்டு பாராயணம் பண்ணணும்னா சாதாரண விஷயம் இல்லை படித்தவங்கள படிக்கணும்னு தான் தெரியும் தனியாக ஒரு ஆள் படிக்கிறது ரொம்ப கஷ்டம் 2 பேர் இருந்தால் கூட மாற்றி மாற்றி படிச்சுக்கலாம் அதனால் எப்படியோ பகவான் அனுகிறதுனால மகான்களுடைய கிருபையினால நல்லபடியாக பூர்த்தி அடையுது இந்த 7வது நாள் பாராயணம் பூர்த்தி பண்ணிடுவோம் இப்போ 6வது நாள் பாராயணம் பூர்த்தி அடைஞ்சது ரொம்ப சந்தோஷம் சித்தபதி ராம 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 சகாலத்தில் நீங்கள் கேட்டு சிரவணம் பண்ணி பகவானுடைய பூர்ண ஆசீர்வாதத்தை பெறணும்னு பிரார்த்தித்துக் கொள்கிறோம் ராம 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 श्री रामनाम संकीर्तन की जय श्रीमद् भागवत भगवान की जय सारसारमण की जय आंजनेय स्वामी की जय राम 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 राम